सायणाचार्याणां वेदभाष्ये अन्यत्र वा तत्र बहुधा मीमांसान्यायानाम् उपयोगः तत्र कृतचरः इति सर्वैः तत्र सम्यक् ज्ञायते एव। तत्रापि तत्र सायणाचार्याः एव मीमांसकमूर्धन्याः आसन्। अन्येपि तादृशाः विद्वांसः सर्वेपि तत्तच्छास्त्रे कृतभूरिपरिश्रमाः तांस्तान् तत्र मीमांसान्यायान् उपयुज्यैव वेदभाष्यं मिमिरे इत्यपि सर्वैः तत्र सम्यक् ज्ञातमेव। तथापि तत्र प्रायः मन्त्रभागेषु मीमांसान्यायानां कथं तत्र उपयोगः भवितुमर्हति, तत्र सूक्ताद्यर्थनिर्णयः कथं वा तत्र कर्तुं शक्यते इति अयमेकः तत्र विषयः। तं विषयम् अधिकृत्य प्रस्तौमि। तत्र यद्यपि अत्र मीमांसान्यायानाम् उपयोगः इति मया यद्यपि विषयः दत्तः अस्ति, तत्र मीमांसान्यायाः इत्युक्तौ न केवलं पूर्वमीमांसान्यायाः सम्भवन्ति, उत्तरमीमांसान्यायाः अपि सम्भवन्ति इति तत्तु सर्वैः ज्ञायते एव। कुतः इत्युक्तौ तत्र वेदवाक्यानाम् अर्थनिर्णयः यथा करणीयः तत्र उभयथापि उभयविधाः अपि न्यायाः तत्र उपकुर्वन्ति इति तत्र सर्वैः ज्ञायते एव। परन्तु अद्य तु मया तत्र उत्तरमीमांसान्यायानाम् उपयोगः न क्रियते, सः अन्यः विषयः। परन्तु अत्र मीमांसान्यायानाम् उपयोगः तत्र कथं कर्तुं शक्यते, तत्र वेदार्थनिर्णये विशिष्य यद्यपि ये न्यायाः उपयुक्ताः अस्माभिः मीमांसाशास्त्रे पठ्यमानाः तत्र न्यायाः प्रायः उपयुक्ताः विध्यर्थ नामधेयादिनिर्णये प्रायः उपयुक्ताः सन्ति। सूक्तार्थनिर्णये तेषां तत्र उपयोगः तत्र बहुविधया न दृष्टः इति सः एकः। तस्मात् तत्र मन्त्रार्थनिर्णये सूक्तार्थनिर्णये सूक्ततात्पर्यनिर्णये कथं वा तत्र न्यायानाम् उपयोगः कर्तुं शक्यते इति अयमेकः विषयः। अस्मिन् विषये तत्र मया एव तत्र आदिभूतेन व्याख्यानं क्रियते इति न मन्तव्यं, तथा मम भ्रान्तिः नास्ति। कुतः इत्युक्तौ तत्र बहुत्र मध्वाचार्यैः अपि अन्यैः अपि आचार्यैः तथा निर्णयः कृतः अस्ति। मन्त्रेषु संहितायां विद्यमानाः ये मन्त्राः अथवा तत्र यानि सूक्तानि, तादृशसूक्तानाम् अर्थनिर्णयः तत्र मीमांसान्यायैः कथं कर्तुं शक्यते इति इत्यादि विषये तत्र बहुविधया चर्चाः तैः कृताः एव सन्ति। तत्र एकम् उदाहरणं तावत् तत्र ज्योतिश्चरणाभिधानादि इत्यादि, ज्योतिरुपक्रमादित्यादि। तत्र विमेकरणापतयतो विचक्षुरुवी इदं ज्योतिर्हृदयाहितं यत् इति तत्र ऋग्वेदस्थसूक्ते ज्योतिः किम् इति विचारे सति तत्र ज्योतिः प्रसिद्धत्वात् अग्निसूक्तस्थत्वाच्च इदं ज्योतिः अग्निरेव इति पूर्वपक्षः। तस्य पूर्वपक्षस्य इदं तावत् उपनिषदन्तर्गतं नास्ति। अयं मन्त्रः संहितान्तर्गतः मन्त्रः। विमेकरणापतयतः विचक्षुर्वी इदं ज्योतिर्हृदयाहितम् इति ऋग्वेदस्थः मन्त्रः। तस्य मन्त्रस्य कथं व्याख्यानं करणीयं, तत्र साधारण अग्निपरतया करणीयं वा अथवा तत्र परमात्मपरतया करणीयं वा इति विचारे सति ज्योतिश्चरणाभिधानादिति सूत्रं प्रवृत्तं। तत्र चरणमित्यस्य विचरणमित्यर्थः। विचरणं कथम् इत्यादि विमे कर्णापतेतो विचक्षुरुवि मम कर्णाः मम कर्णौ मम मनः इत्यादिकं तस्मात् ज्योतिषः दूरे विचरन्ति इति तत्र विचरणाभिधानात् ज्योतिः ब्रह्म एव इति तत्र एकं निर्णीतमस्ति। परन्तु सः विषयः मम अद्य प्रतिपाद्यः नास्ति। मन्त्राणां व्याख्याने तत्र उपात्तः हेतुः न्यायः कः इत्युक्तौ चरणाभिधानमिति। तत्र चरणं तावत्
विचरणाभिधानम् इत्यर्थः। विचरणं तावत् तत्र ब्रह्मणः लिङ्गम् इति। तस्मात् श्रुतिलिङ्गवाक्यप्रकरणस्थानसमाख्यासु अन्तर्गतं यद् लिङ्गम् अस्ति तल्लिङ्गमाश्रित्य तत्र सूक्तार्थनिर्णयः तैः कृतः अस्ति। तद्वत् ज्योतिरुपक्रमादित्यत्र उपक्रमे तावत् ज्योतिषः, परन्तु तत्र ज्योतिः इत्युक्तौ तत्र संहितान्तर्गतं ज्योतिः न, संहितायाम् उक्तं ज्योतिः नास्ति, सः विषयः अन्यः। तत्र उपक्रमन्यायमाश्रित्य तत्र अर्थनिर्णयः कृतः अस्ति। एवं रीत्या तत्र न केवलं मध्वाचार्यैः, अन्यैरपि आचार्यैः, शङ्कराचार्यैः, रामानुजाचार्यैः तत्तत् सूत्रेषु पूर्वमीमांसान्यायाः तत्र बहुधा सञ्चारिताः एव इति सर्वेषां विदुषां तत्र गम्यमेव अस्ति। तथापि अस्मद्बुद्ध्यनुसारेण तत्र इदानीं सूक्तानाम् अर्थनिर्णयः कथं करणीयः इति विषये मम इदानीं प्रयत्नः अस्ति। कुतः इत्युक्तौ अस्माभिः तत्र आदिमग्रन्थः ऋग्वेदः सः अध्येतव्यः इति अस्माकं तत्र निश्चयः। ऋग्वेदस्य अर्थनिर्णयं वयं प्राप्स्यामः इत्यपि अस्माकं कृतो निश्चयः, वयं च कृतनिश्चयाः। तदनुसारेण किञ्चिदिव युञ्जन्ति सूक्तम् अधिकृत्य मया तत्र उपन्यासः क्रियते। अत्र दोषाः सन्ति चेत् तत्र अवश्यं, कुतः इत्युक्तौ अयं विषयः सर्वथा यत्र कुत्रापि ग्रन्थे लिखितः नास्ति, न वा सूचितः, न वा तत्र ऊहितः। अयं प्राथम्येन एव अयं विषयः मया प्रस्तूयते। तस्मात् तत्र ये केचन दोषाः सन्ति चेदपि तद्विषये वयं तत्र अवश्यं तद् चर्चां कुर्मः। अस्तु, अत्र मया तत्र इदं युञ्जन्ति ब्रध्नमरुषं चरन्तं परितस्थुषः रोचन्ते रोचनादिवि इति ऋग्वेदे तत्र विद्यमानः तत्र षष्ठसूक्ते, ऋग्वेदे प्रथममण्डले तत्र षष्ठं सूक्तं युञ्जन्ति सूक्तं। युञ्जन्ति सूक्तम् इति अस्य नाम अस्ति वा न वा इति अत्र विषये अहं तत्र किमपि न वदामि। कुतः इत्युक्तौ तत्र एकैकस्य सूक्तस्य तथा नामानि तावत् अस्माकं पूर्वजैः न निर्दिष्टानि सन्ति। परन्तु कदाचित् अस्माभिः तत्र यदेव सूक्तस्य आदिमं पदमस्ति तादृशपदं तत्र स्वीकृत्य, यथा इदानीं यस्ते मन्यो इत्यस्य मन्युसूक्तम्, अस्य वामस्य फलितस्य होतुः इत्यस्य सूक्तस्य अस्य वामीयसूक्तम् इत्यादि उपदेशः, तद्वत् युञ्जन्ति सूक्तमिति मया इदानीम् अस्य तत्र निर्देशः कृतः अस्ति। अत्र पश्यन्तु, युञ्जन्ति ब्रध्नमरुषं चरन्तं परितस्थुषः रोचन्ते रोचनादिवि इति अयं प्रथमो मन्त्रः। अस्य मन्त्रस्य किं प्रतिपाद्यमिति अयमेव अत्र अस्माकं तत्र विषयः भवति अद्य। इतः प्राक् विद्यमानं सूक्तमपि इन्द्रसूक्तमेव अस्ति, इतः अग्रे विद्यमानं सूक्तमपि इन्द्रसूक्तमेव अस्ति। तथापि अस्मिन् सूक्ते, अस्मिन् मन्त्रे कस्य प्रतिपादनं भवति इति अयं तत्र विषयः अस्ति। इतः प्राक्तनं सूक्तं तावत् आत्वेत निषीदत इन्द्रमभिप्रगायत इति तत्र सूक्तमस्ति। तत्र सर्वत्रापि सूक्ते प्रायः अन्यस्य देवस्य तत्र प्रतिपादनं नास्ति, किन्तु इन्द्रस्यैव प्रतिपादनमस्ति। तत्तु पञ्चमं सूक्तं। ततः अग्रे विद्यमानं इदं षष्ठं सूक्तं युञ्जन्ति ब्रध्नमरुषम् इति। अनन्तरं विद्यमानं सूक्तमपि इन्द्रमिद्गाथिनो बृहद् इन्द्रमर्केभिरर्किणः इन्द्रं वाणीरनूषत इति इन्द्रसूक्तमेव अस्ति। तन्मध्यपतितम् इदं सूक्तम्। अस्मिन् सूक्ते अनेकत्र तत्र स्पष्टमेव अस्ति, तत्र लिङ्गात् अर्थनिर्णयः कृतः एव।
परन्तु यत्र लिङ्गं नास्ति तत्र कथं वा तत्र अर्थनिर्णयः इति अयं विषयः। इदानीं पश्यन्तु, अत्र प्रथमं मन्त्रद्वयम् इदमस्ति, युञ्जन्ति ब्रध्नमरुषं चरन्तं परितस्थुषः रोचन्ते रोचनादिवि इति। अत्र युञ्जन्ति इति बहुवचनमस्ति, ब्रध्नमरुषम् इत्यपि अत्र ब्रध्नः इति एकं पदम्, एकवचनान्तं पदम्, अरुषं चरन्तं परितस्थुषः इति। अत्र ब्रध्नम् इति द्वितीयाविभक्त्यन्तम्, अरुषं चरन्तम् इत्यपि तथैव। इदानीम् अत्र विशेष्यं किमिति तत्र नास्ति। युञ्जन्ति ब्रध्नम् इति तत्र ब्रध्नम् इति विशेषणतया अपि स्वीकर्तुं शक्यते, एवमेव अरुषम् इत्यपि तत्र विशेषणतया स्वीकर्तुं शक्यते, चरन्तम् इत्यपि विशेषणतया स्वीकर्तुं शक्यते, अथवा तत्र इदमेव विशेषतयापि तत्र स्वीकर्तुं शक्यते। परितस्थुषः इति द्वितीयाविभक्त्यन्तं तत्र द्वितीया बहुवचनान्तं पदं, तत्र ये स्थावराः पदार्थाः तान् स्थावरान् पदार्थान् परिचरन् एकः पदार्थः तं परिचरन्तं युञ्जन्ति इत्यर्थः। एवञ्च अत्र प्रथमपादद्वयस्य अयमर्थः सम्भवति, युञ्जन्ति ब्रध्नमरुषं। तत्र ये केचन विशेष्यभूताः पदार्थाः सन्ति, ते विशेषभूताः पदार्थाः के इत्येव अत्र प्रश्नः। परन्तु सः एव प्रश्नः नास्ति, किन्तु तत्र योजनकर्मीभूतं वस्तु किमित्यपि अत्र अयं प्रश्नः भवति। कुतः इत्युक्तौ युञ्जन्ति इति बहुवचनप्रतिपाद्यं किमपि अस्ति इति अस्माभिः ज्ञायते, परन्तु युञ्जन्ति के युञ्जन्ति इति एकः प्रश्नः। अनन्तरं कं युञ्जन्ति इत्यपि प्रश्नः। कुतः इत्युक्तौ तत्र ब्रध्नमरुषम् इति अत्र इन्द्रः मरुत् इत्यादिरीत्या तादृशानि पदानि अत्र न लक्ष्यन्ते, तस्मात् कं युञ्जन्ति इत्यपि एकः विषयः। अनन्तरं रोचन्ते रोचनादिवि इति पृथगेकं तत्र अवलोक्यते अस्मिन् मन्त्रे। रोचना रोचनानि इति बहुवचनान्ततया व्याख्यातं। रोचनानि इदं तावत् वेदे बहुत्र एवं रीत्या दृश्यते। रोचनानि दिवि रोचन्ते इति अयं तत्र प्रथमो मन्त्रः। द्वितीयमन्त्रेपि एवमेव अस्ति, युञ्जन्त्यस्य काम्या हरि विपक्षसारथे शोणाधृष्णु निर्वाहसा इति अयं तत्र एकः मन्त्रः, द्वितीयः मन्त्रः। अत्रापि अस्य इत्यस्ति, कस्य इति नास्ति, तस्मात् तत्र सर्वनाम पदेन अस्य इत्यनेन कस्य ग्रहणमिति एकः विषयः। अनन्तरं युञ्जन्ति इत्यस्य यत् युजर्योगे इति क्रियापदात् इति धातोः निष्पन्नस्य कर्तृपदं किम् इति तत्रापि अयमेव विषयः। परन्तु अस्य काम्या हरि विपक्षसारथे इति तत्तु स्पष्टमस्ति। काम्या काम्यौ हरि विपक्षसौ रथे युञ्जन्ति। कुत्र युञ्जन्ति इति प्रश्नस्य उत्तरं तत्र लब्धमस्ति, रथे युञ्जन्ति। कौ युञ्जन्ति इत्युक्तौ हरि युञ्जन्ति। हरि नाम द्वौ अश्वौ युञ्जन्ति। अश्वौ कथं स्तः इति विषये शोणाधृष्णु निर्वाहसा इति तत्र हरि इति तत्र कर्मपदं। हरि इत्यस्य अनेके अर्थाः तत्र सम्भवन्ति, तदस्तु। शोणाधृष्णु निर्वाहसा इति तस्य हरियोः एव विशेषणं शोणौ धृष्णु निर्वाहसौ इति वेदे एवं रीत्या तत्र प्रयोगः इत्येवं रीत्या इयं स्थितिः। अत्र अनुक्रमणिकायाम् एवं व्याख्यातम्। तत्र अनुक्रमणिका वाक्यमेवम् अस्ति, सुरूपकृत्नुं दश ऐन्द्रम् आतु युञ्जन्ति आदः इत्येताः षण्मारुत्यः व्योळुचित् इन्द्रेण इति ऐन्द्रयो च इति। प्रथमः तत्र तिस्रः ऋचः ऐन्द्रियः ऋचः अस्मिन् सूक्ते। युञ्जन्ति इत्यत्र
युञ्जन्ति इत्यादि आरभ्य इदं सूक्तं यदस्ति तस्मिन् सूक्ते युञ्जन्ति इत्याह इति आहेति एताः तत्र आद्याः तिस्रः ऐन्द्रयः ऋचः इति। एवञ्च युञ्जन्ति ब्रध्नमरुषम् इत्यस्यापि इन्द्रः देवता, युञ्जन्ति अस्य काम्या इत्यस्यापि इन्द्रः, केतुं कृण्वन् केतवे इत्यस्यापि इन्द्रः देवः इत्येवं रीत्या तत्र तिस्रः तत्र आद्यास्तिस्रः तत्र ऐन्द्र्यः ऋचः सन्ति। अन्तिमा ऋक् अत्र ऐन्द्री इति सः अन्यः विषयः। तत्र अन्तिमा ऋक् तत्र अत्यन्तं स्पष्टा अस्ति। इदो वा सातिमीमहे दिवो वा पार्थिवा दधि इन्द्रं महो वा रजसः इति तत्रापि इन्द्रम् इति शब्दस्य श्रवणात् तदपि अत्यन्तं स्पष्टमस्ति। एवमेव तन्मध्ये अन्याः अपि ऐन्द्र्यः ऋचः सन्ति। ताः कथम् इत्युक्तौ इदानीं पश्यन्तु। वीळुचित् आरुजत्नुभिः गुहाचिदिन्द्रवह्निभिः इत्यस्ति। वीळुचित् आरुजत्नुभिः गुहाचिदिन्द्रवह्निभिः इति अयं तावत् पञ्चमो मन्त्रः। अत्र पञ्चममन्त्रेपि एवमेव इन्द्रपदं तत्र श्रूयते। तस्मात् अत्रापि इन्द्रः देवः अस्ति इति तदपि स्पष्टमेव अस्ति। अनन्तरं तत्र षष्ठमन्त्रे देवयन्तो यथा मतिमच्छा विदद्वसंगिरः महामनुषतो व्रतमिति श्रुतम् इत्यत्र कर्तृपदं वा कर्मपदं वा स्पष्टं नास्ति। तत्र मरुतः अत्र देवताः इति तत्र व्याख्यातमस्ति। अनन्तरं सप्तममन्त्रेपि स्पष्टमस्ति। इन्द्रेण संहितृक्षसे संजग्मानो अभिभ्युषा इति तत्र इन्द्रपदमस्ति। तस्मात् इन्द्रः देवः इति तत् स्पष्टमस्ति। अष्टमे पुनः तत्रापि इन्द्रशब्दः तावदस्ति, परन्तु तत्र अष्टमस्य देवः इन्द्रः देवता इन्द्रः इति तत्र नोक्तमस्ति। तथापि इन्द्रस्य गणैः काम्यैः इति तत्र उक्तत्वात् इन्द्रस्य गणाः इन्द्रस्य काम्याः गणाः मरुद्गणाः इत्येवं रीत्या तत्र व्याख्यातमस्ति। तस्मात् मरुतः देवता इत्यादि एवं रीत्या अत्र स्थितिः। अत्र युञ्जन्ति ब्रध्नमरुषम् इत्यत्र अयं विषयः कथम् इत्युक्तौ अत्र यदा इदानीं वर्तमानेषु वेदभाष्येषु तत्र सायणाचार्याणां रीत्या व्याख्यानं तत्र केवलं सायणाचार्याणां रीत्या, किन्तु तत्र तैत्तरीयब्राह्मणे शतपथब्राह्मणे च एवं रीत्या तत्र व्याख्यातमस्ति। तत्र युञ्जन्ति ब्रध्नमरुषं चरन्तं परितस्थुषः इति। तत्र युञ्जन्ति इत्यस्य बहुवचनस्य प्रतिपाद्यं किम् इत्युक्तौ तत्र सर्वे प्राणिनः परितः अवस्थिताः सर्वे प्राणिनः इन्द्रं युञ्जन्ति। इन्द्रमिति तत्र स्पष्टं तु अत्र पदं तु नास्ति, किन्तु तत्र सर्वे प्राणिनः इन्द्रं स्वकीयतया युञ्जन्ति योजयन्ति, स्वकीये कर्मणि देवतात्वेन सम्बद्धं कुर्वन्ति। सर्वे प्राणिनः इन्द्रं तत्र स्वकीयकर्मणि देवतात्वेन सम्बद्धं कुर्वन्ति इति व्याख्यानं। ब्रध्नमिति शब्दः अत्र अस्ति, अरुषमिति अस्ति, चरन्तमित्यपि अस्ति। अत्र तेषां शब्दानां विशेषणत्वं वा विशेष्यत्वं वा इति विचारे तत्र ब्रध्नः इति शब्दः क्वचित् प्रसिद्धार्थः अस्ति, तत्र सूर्यार्थकः। तस्मात् तत्र युञ्जन्ति इत्यस्य कर्मीभूतम् एकं समर्पयति ब्रध्नपदं। तस्मात् ब्रध्नं युञ्जन्ति। तत्र इन्द्रः एव ब्रध्नरूपेण सर्वत्र अस्ति। कुतः इत्युक्तौ अयम् इन्द्रः अत्यन्तं परमेश्वरः अस्ति। परमेश्वरत्वात् तस्य सामर्थ्यम् अत्यन्तम् अधिकं। सामर्थ्ययुक्तत्वात् सः कदाचित् सूर्यरूपेण चरति, कदाचित् अन्यरूपेण चरति इत्यादि रीत्या इन्द्रस्यैव अनेकानि रूपाणि अत्र उच्यन्ते इति व्याख्यानम्। एवञ्च इन्द्रः ब्रध्नरूपेण अत्र स्तूयते। सः एव अरुषः, अरुक् इति वा अरुषः इति वा
सः एव अग्निरूपेणापि अस्ति। तत्र अरुषः इत्यस्य अनेके अर्थाः सम्भवन्ति, परन्तु रोषरहितः, हिंसारहितः, हिंसकरहितः यः अग्निः, तादृश अग्निरूपेण अयम् इन्द्रः अस्ति। एवञ्च सः दिवि ब्रह्मरूपेण अस्ति, भूमौ अरुषरूपेण हिंसकरहितेन अग्निरूपेण अस्ति। एवमेव अन्तरिक्षे मध्ये विद्यमानः इन्द्रः तत्र चरद्रूपेण अस्ति। चरत् कः इत्युक्तौ तत्र चरन् वायुः सर्वत्र सञ्चरति, वागति गन्धनयोः इत्येव, तस्मात् सर्वदा सः सञ्चरन् वर्तते। तस्मात् अत्र तादृश चरद्रूपेण इन्द्रः एव अस्ति। एवञ्च एतादृश रूपत्रयेण वर्तमानम् इन्द्रं परितस्थुषः, परितः अवस्थिताः सर्वे लोकाः युञ्जन्ति, स्वकीयकर्मणि तं देवतात्वेन सम्बद्धं कुर्वन्ति इति अस्य एकं व्याख्यानम्। आदौ तस्य व्याख्यानमस्ति। रोचन्ते रोचनादिवि इत्यस्यापि तथैव व्याख्यानं करणीयं। रोचनानि तत्र अत्यन्तं दीप्तिमन्ति, तत्र नक्षत्रादीनि दिवि रोचन्ते, प्रकाशन्ते। कथं प्रकाशन्ते इत्युक्तौ इन्द्रस्यैव मूर्तिविशेषभूतानि इमानि सर्वाण्यपि सन्ति। तस्मात् अयम् इन्द्रः ब्रह्मरूपेण अस्ति, अग्निरूपेण अस्ति, वायुरूपेण अस्ति, एवमेव नक्षत्रादिरूपेण अस्ति इति इन्द्रस्य स्तोत्रमिति अत्र व्याख्यानं अनुक्रमणिकानुसारेण, एवमेव तत्र तैत्तिरीयब्राह्मणानुसारेण, शतपथब्राह्मणानुसारेण च कृतमस्ति। इदानीम् अत्र पश्यन्तु, तैत्तिरीयसंहितायामपि एते मन्त्राः, त्रयः मन्त्राः तत्र उक्ताः सन्ति। युञ्जन्ति प्रज्ञमरुषं चरन्तं परितस्थुषः रोचन्ते रोचनादिवि इत्यादि मन्त्रत्रयम्। अस्य व्याख्यानं तैत्तिरीयब्राह्मणेपि कृतमस्ति। एवमेव तत्र शतपथब्राह्मणेपि कृतमस्ति। युञ्जन्ति ब्रध्नमित्याह असो वा आदित्यो ब्रध्नः आदित्यमेव अस्मै युनक्ति। तस्मात् असो वा आदित्यो ब्रध्नः इति तत्र अत्यन्तं स्पष्टमेव आदित्यस्य ब्रध्नत्वम् उक्तम्। अरुषमित्याह अग्निर्वा अरुषः अग्निमेवास्मै युनक्ति। तत्र चरन्तम् इति चरन्तमित्याह वायुर्वै चरन् वायुमेव अस्मै युनक्ति इति तत्र ब्राह्मणानुसारेण अत्र कृतमस्ति। अनन्तरम् अत्र चरन्तं परितस्थुषः इति तद् एकं पदमस्ति। तस्य कः अर्थः इति विचारे, इमै वै लोकाः परितस्थुषः, इमानेव अस्मै लोकान् युनक्ति इति लोकत्रयवर्तिनः प्राणिनः इति तत्र प्रथमान्ततया स्वीकृत्य एते सर्वे प्राणिनः इन्द्रं स्वकीयकर्मणि देवतात्वेन युञ्जन्ति इति इदं व्याख्यानम्। एवमेव शतपथब्राह्मणेपि युञ्जन्ति ब्रध्नमरुषं चरन्तमिति असो वा आदित्यो ब्रध्नः अरुषः अममेव अस्मै आदित्यं युनक्ति स्वर्गस्य लोकस्य समष्ट्यै इति तत्र प्रकारान्तरेण किञ्चित् व्याख्यातम्। असो वा आदित्यः ब्रध्नः अरुषः, सः एव आदित्यः एव ब्रध्नः, सः एव अरुषः, अममेव अस्मै आदित्यं युनक्ति स्वर्गस्य लोकस्य समष्ट्यै इति तत्र व्याख्यानं कृतमस्ति। इदं व्याख्यानं तत्र अधिकृत्य अस्माभिः तत्र विचारणीयम्। अस्मिन् मन्त्रे इन्द्रस्य प्रतिपादनं भवति वा, अथवा तत्र युञ्जन्ति इति बहुवचनप्रतिपाद्याः अन्ये केचन पदार्थाः अत्र प्रतिपादिताः भवन्ति वा इति अयं तत्र विषयः। इदानीं तत्र अनुक्रमणिकाद्यनुसारेण तत्र उभयथापि वादः अस्ति। तत्र अग्निः, वायुः, आदित्यः इति तिस्रः देवताः इति एकः पृथक् पक्षः। एताः तिस्रः देवताः तत्र वेदे प्रधानतया प्रतिपादिताः इति। अथवा तत्र एक एव वा महती देवता, सा एव देवता तत्र अग्निवायु आदित्यादिरूपेण आदित्यरूपेण स्तूयते इत्यपि पक्षः तत्र उक्तः अस्ति।
अग्निवायु आदित्यरूपेण तस्य स्तोत्रमिति सः अन्यः विषयः। परन्तु अत्र युञ्जन्ति इति बहुवचनप्रतिपाद्य कर्तृनिष्ठक्रियाकर्म इन्द्रः इति स्वीकारे इन्द्रस्यैव ब्रध्नत्वं तस्यैव स्वीकरणीयं, तस्यैव अरुषत्वं स्वीकरणीयं, तस्यैव चरत्वं परिस्वीकरणीयम्। एवमेव तत्र तस्यैव रोचनत्वं तत्र नक्षत्रादिरूपत्वं स्वीकरणीयम्। अत्र तु पदानि तादृशानि पदानि न सन्ति इति सः एकः अत्र अस्माकं कृते क्लेशः भवति। तत्र इन्द्रवाचकं पदमेव अत्र नास्ति, तस्मात् अत्र इन्द्रः ब्रध्नादिरूपेण अत्र प्रतिपाद्यते इति वक्तुं न शक्यते। किञ्च अस्माभिः यत् तत्र तैत्तिरीयब्राह्मणवाक्यं दृष्टं, तैत्तिरीयब्राह्मणेपि तत्र सम्यक् अस्माभिः अवलोकयितुं शक्यते। अत्र ब्रध्नादिरूपेण अयम् इन्द्रः अत्र प्रतिपाद्यते इति नास्ति, किन्तु असौ वा आदित्यः ब्रध्नः, ब्रध्नं युञ्जन्ति, अरुषं युञ्जन्ति, अग्निं युञ्जन्ति, अनन्तरं तत्र चरन्तं युञ्जन्ति इति तावदेव अत्र अस्ति। तत्र इन्द्रः ब्रध्नादिरूपेण अत्र ब्रध्नरूपेण अग्निरूपेण वायुरूपेण अत्र प्रतिपाद्यते इति तन्नास्ति। तस्मात् तत्र लिङ्ग तत्र अस्माकं तत्र स्पष्टतया इन्द्रश्रुत्यभावः अत्र अस्माभिः तत्र स्पष्टतया अवलोकयितुं शक्यते। इन्द्रश्रुत्यभावेपि इन्द्रस्य प्रतिपादनमिति सः एकः अस्माकं क्लेशकरः। इन्द्रश्रुतिः इत्युक्तौ इदानीं सा श्रुतिः मीमांसकोक्तश्रुतिः भवितुं शक्नोति, परन्तु मीमांसकानां श्रुतिः तावत् निरपेक्षो रवश्रुतिः यथा इन्द्रगार्हपत्यम् उपतिष्ठते इत्यादिषु गार्हपत्यमिति द्वितीया श्रुतिः इत्याद्यस्ति, तथापि अभिधात्रीश्रुतिः तत्र सा तत्र स्वीकर्तुं शक्यते। एवञ्च अभिधात्र्याः इन्द्रश्रुतेः अभावः अत्र एकः क्लेशः। एवमेव युञ्जन्त्यस्य काम्या हरि विपक्षसारथे इत्यत्रापि अयमेव अस्माकं क्लेशः अस्ति। इन्द्रश्रुत्यभावः इति एकः क्लेशः अस्ति। किञ्च सर्वत्रापि मन्त्रेषु प्रायः एवं रीत्या व्याख्यानं करणीयं यत् तत्र क्रियापदेन प्रधानक्रियापदेन बोध्यते तत् तस्य मन्त्रस्य प्रतिपाद्यमिति। यथा इदानीम् अत्रैव चतुर्थे मन्त्रे आदः स्वधामनु पुनर्गर्भत्वमेरिरे दधाना नाम यज्ञम् इति चतुर्थो मन्त्रः। अस्मिन् चतुर्थमन्त्रे तावत् पुनः गर्भत्वं प्राप्तवन्तः केचन पदार्थाः प्रतिपाद्यन्ते। ते प्रधानक्रियाप्रतिपाद्याः, ते प्रधानक्रियापदेन प्रतिपाद्याः ते पदार्थाः एव अत्र प्रतिपाद्याः। ते पदार्थाः के इत्युक्तौ तत्र मरुद्गणाः इति तत्र व्याख्यानं कृतमस्ति। तस्मात् अत्रापि युञ्जन्ति ब्रध्नमरुषं चरन्तं परितस्तुषः इति अत्र अस्माकं प्रधानक्रियापदप्रतिपाद्यम् अत्र इन्द्ररूपं वस्तु नास्ति, किन्तु अत्र अन्यदेव किमपि प्रतीयते। तादृशः पदार्थः कः इति अत्र विचारः। अत्र उपक्रमादि न्यायानां सञ्चारः कर्तुं शक्यते इति तत्र मदीयः आशयः। अत्र कथम् उपक्रमः एव नास्ति खलु, उपक्रमे किमपि नास्ति एव खलु इति अत्र पुनः प्रश्नः भवति। कुतः इत्युक्तौ युञ्जन्ति इति तत्र एकवारं तत्र युञ्जन्ति शब्दः अस्ति, युञ्जन्त्यस्य काम्या इत्यत्रापि युञ्जन्ति शब्दः अस्ति। युञ्जन्ति शब्दस्य कदाचित् अभ्यासः भवितुं शक्नोति, परन्तु केन वा अत्र तत्र लिङ्गेन केन वा तत्र न्यायेन अत्र अस्य मन्त्रस्य प्रतिपाद्यं वस्तु निर्णीयते इति विचारे अस्माभिः तत्र एवं तत्र ज्ञातुं शक्यते। तत्र समाख्याद्यनुसारेण अन्यत्र वेदेषु यथा अस्य मन्त्रस्य पाठः अस्ति तदनुसारेण सा समाख्या इति स्वीक्रियते चेत्
कुतः इत्युक्तौ समाख्या इत्यस्य समाख्ययौगिकशब्दः इत्यपि व्याख्यानं कृतं, परन्तु मन्त्रान्तरसमाख्याः अपि बहुत्र दर्शिताः सन्ति। सः एकः विषयः। किञ्च इदानीं अयमेकः अपि अत्र प्रधानः विषयः भवति। इमे सर्वे मन्त्राः अपि आदितः आरभ्य तत्र द्वादशोत्तरं शतं मन्त्राः मधुच्छन्दसः मन्त्राः सन्ति। मधुच्छन्दाः तेषां मन्त्राणां ऋषिः, तेन मधुच्छन्दासः दृष्टाः सर्वे मन्त्राः। तस्मात् तेषां मन्त्राणाम् एकवाक्यता कदाचित् अस्माभिः अवलोकयितुं शक्यते। तस्मात् पूर्वसूक्तं स्वीकृत्य अस्माभिः पूर्वसूक्त एकवाक्यतां यदि अस्मिन् सूक्ते आपादयामः तर्हि अत्र अस्माकं किमपि तत्र समाधानं प्रतीयते। एवमेव तत्र वेदान्तर समाख्यां वयं पश्यामश्चेत् तदापि अस्य प्रश्नस्य समाधानम् अस्माभिः तत्र प्राप्तुं शक्यते। अत्र कथम् इत्युक्तौ इदानीं पश्यन्तु, अत्र किञ्चित् अत्र अत्यन्तं लघु अस्ति। कदाचित् इदानीं किञ्चिदिव दृश्यते इति मन्ये। युञ्जन्ति ब्रह्ममरुषं चरन्तं परितुष्टः इति अयं तत्र इदं षष्ठं सूक्तमस्ति। इतः प्राक् तत्र विद्यमानं सूक्तं तदपि इन्द्रसूक्तमेव मया यथा उक्तं तद्वत्, परन्तु अत्र अक्षितोति सनेदिमं वाजमिन्द्रसहस्रिणं यस्मिन् विश्वानि पुंस्या इति तत्र एकं मन्त्रं वयं तत्र द्रष्टुं शक्नुमः। यद्यपि तस्मिन्नपि सूक्ते इन्द्रः एव प्रतिपाद्यः अस्ति, इन्द्रस्यैव अयं मन्त्रः, परन्तु इन्द्रस्य प्रतिपादनेपि बहुवचनसामञ्जस्यं कथमिति अत्र अयं प्रश्नः। तत्र आत्वेतदा निषीदत इन्द्रमभिप्रगायत इत्यादि अयं तत्र सूक्तविशेषः आरब्धः अस्ति। परन्तु इतः प्राक् युञ्जन्ति ब्रह्ममरुषम् इत्यस्य प्राक् विद्यमानः मन्त्रः मानवमर्ता अभिद्रुहन्तु नूनाम् इन्द्रगिर्वणः ईशानो अयवया वधम् इति मन्त्रः, तत्रापि इन्द्रः प्रतिपाद्यः। परन्तु अक्षितोति सनेदिमं वाचमिन्द्रसहस्रिणं यस्मिन् विश्वानि पुंस्या इति तत्र यदस्ति, अयं तत्र अस्माकं युञ्जन्ति इति मन्त्र इति मन्त्रस्य विशेष्यसमर्पकमस्ति। कथमित्युक्तौ अयम् इन्द्रः अक्षितोतिः, अक्षित अभिप्रायः, अहिंसित अभिप्रायः अस्ति। सः इमम् अस्माकं चरुं सनेत्, तत्र षणु इति धातुः, षणुदाने इति धातुः, अस्माकं वाजम् अस्मभ्यं वाजं सनेत्, तत्र अन्नं दद्यात्, सहस्रणम् अन्नं दद्यात्, यस्मिन् विश्वानि पौंस्या इति। अत्र पौंस्या इति पदं पौंस्यानि इति तत्र बहुवचनार्थकं। यस्मिन् इन्द्रे विश्वानि पौंस्यानि तत्र सन्ति इत्युक्तौ तत्र अत्यन्तम् अपरिमितानि वीर्याणि सन्ति। इन्द्रस्य नु वीर्याणि प्रवोचम् इति मन्त्रप्रतिपाद्यानि यानि वीर्याणि सन्ति तान्येव अत्रापि यस्मिन् विश्वानि पौंस्या इत्यत्र प्रतिपादितानि सन्ति, तानि अस्मिन् विशेष्यानि भवन्ति। युञ्जन्ति ब्रह्ममरुषं चरन्तं परितस्तुषः रोचन्ते रोचनादेवी इत्यत्र। तस्मात् कानि युञ्जन्ति, इन्द्रस्य पौंस्यानि युञ्जन्ति। कं युञ्जन्ति इत्युक्तौ तत्र ब्रध्नं युञ्जन्ति, अरुषं युञ्जन्ति, चरन्तं युञ्जन्ति, परितस्तुषः इत्यादि युञ्जन्ति। एवमेव रोचन्ते रोचनादेवी इति इदं पृथगेव किमपि प्रतीयते। उभयथापि तत् अस्माभिः तत् व्याख्यानं कर्तुं शक्यते। इन्द्रस्य वीर्याणि तत्र सूर्यं यः अरुणः सूर्यः अस्ति, परितस्थुषः इत्युक्तौ स्थावरान् गिरीन्
परितः यः चरन् सूर्यः अस्ति तं सूर्यं तत्र युञ्जन्ति स्वकीय यात्रायां स्थापयन्ति इन्द्रस्य वीर्याणि सूर्यं स्वकीय यात्रायां स्थापयन्ति इति अस्य मन्त्रस्य उपक्रम अनुसारेण व्याख्यानं तत्र करणीयम् इति अन्यथा परितस्तुषः इति तत्र परितः वर्तिनः सर्वे लोकाः इत्यर्थस्वीकारे तत्र द्वितीयान्तस्य परितस्तुषः इति शब्दस्य प्रथमान्ततया व्याख्यानं करणीयं स्यात् अत्र तु स्वारस्यमस्ति तस्तुषः स्थावरान् गिरीन् परिचरन्तं तान् गिरीन् परितः चरन्तम् अरुषम् अरुणवर्णं ब्रध्नं तत्र इन्द्रं सूर्यं तत्र ब्रध्नः इति अत्यन्तं सः तत्र बृहन् वृद्धो अस्ति तादृशं सूर्यं युञ्जन्ति स्वकीयपथे स्थापयन्ति कानि स्थापयन्ति युञ्जन्ति स्थापयन्ति कानि स्थापयन्ति इत्युक्तौ तत्र इन्द्रस्य पौंस्यानि स्थापयन्ति इति व्याख्यानम् अत्र इन्द्रस्य पौंस्यानि इत्युक्तौ तत्रापि इन्द्रः कः इत्युक्तौ इति परमेश्वर्ये तत्र योगः अथवा रूढिर्वा भवेत् परमैश्वर्यं यस्य अस्ति तादृशः इन्द्रः अत्र तत्र सर्वे वेदाः यत् पदमामनन्ति इत्यादि उक्तत्वात् सर्वैः पदैः प्रतिपाद्यः एकः देवः सः देवः अग्नि यमादि शब्दैरपि प्रतिपाद्यः इन्द्रादि शब्दैरपि प्रतिपाद्यः परन्तु सः एव सर्वनियामकः सः एव इन्द्रः तादृश इन्द्रस्य सः एव ब्रह्मादि शब्दैरपि प्रतिपाद्यते तादृश इन्द्रस्य पौंस्यानि तस्तुषः तत्र परिचरन्तम् अरुणम् अरुषं ब्रध्नं युञ्जन्ति स्वकीयपथे स्थापयन्ति रोचन्ते रोचनादिभिः इत्यस्यापि तथैव व्याख्यानम् अस्यैव इन्द्रस्य पौंस्यैः रोचनानि दिवि रोचन्ते इति अत्र व्याख्यानं कर्तुं शक्यते अस्य व्याख्यानस्य किं स्वारस्यं कथं वा तत्र पूर्वसूक्तस्थ पौंस्यपदम् अत्र कर्तृतया अत्र स्वीक्रियते इति एकः तत्र प्रश्नः भवेत् परन्तु अस्य प्रश्नस्य समाधानं तावत् वयं वेदान्ते द्रष्टुं शक्नुमः तत्र अथर्ववेदे इदमेव सूक्तं प्रकारान्तरेण पठ्यते तद् अहं तत्र प्रदर्शयामि तत् कथमस्ति इत्युक्तौ अथर्ववेदे इदानीं पश्यन्तु अस्माकं तत्र यत् पञ्चमं सूक्तमस्ति तस्मिन् पञ्चमसूक्तेपि इदमेव तत्र इन्द्रः एव प्रतिपाद्यते परन्तु पञ्चमं सूक्तम् अत्र ऋग्वेदे आरभ्यते आत्वेता निषेधत इन्द्रमभिप्रजायत इत्याद्यारभ्य तत्र मन्त्रद्वयं विहाय आत्वेता इति एकं पुरोतमं पुरोणाम् इति एकं इति मन्त्रद्वयं विहाय तत्र अथर्ववेद इदं सूक्तम् आरब्धं सघानो योग आभूवत् सप्राये सवृन्ध्याम् इति अस्माकं ऋग्वेदे यः तृतीयो मन्त्रः सः तत्र प्रथमो मन्त्रः तदारभ्य अत्र अस्माकं यत् षष्ठं सूक्तं तत्र षष्ठसूक्तेपि विद्यमानं मन्त्रत्रयं स्वीकृत्य तत्र एकमेव सूक्तं तत्र सम्पन्नमस्ति तत्र पश्यन्तु सप्तमो मन्त्रः तत्र आनुपूर्वी तथैव अस्ति आनुपूर्व्यां कोऽपि भेदः नास्ति अक्षितोति स्तनेदिमं वाजमिन्द्रसहस्रणं यस्मिन् विश्वानि पौंस्या इति सप्तमः मानोमर्ता इति सप्तमः तत्रापि तनूनाम् इन्द्रगिर्वणः इति इन्द्रपदमस्ति इन्द्रस्य पौंस्यानि एव तत्र प्रतिपाद्यानि इति तत्रापि इन्द्रविवादं तान्येव कुतः इत्युक्तौ तत्र बहुवचनेन प्रतिपाद्यानि अव्यवहित पूर्वं यानि बहुवचनेन प्रतिपाद्यानि इन्द्रस्य पौंस्यानि तानि अत्र युञ्जन्ति ब्रध्नमरुषम् इत्यस्य युञ्जन्त्यस्य काम्या इत्यस्य तत्र कर्तृतया तत्र स्वीकरणीयानि कुतः इत्युक्तौ उपक्रमात् एवमेव समापयामि इदानीमेव तत्र समयः महान् तत्र व्यतिक्रान्तो अस्ति तथापि मदीयं वक्तव्यं तत्र भवद्भिरपि उक्तं खलु सर्वैः श्रोतव्यम् इति तदर्थं तत्र एवम् अत्रापि उपक्रमः एवमस्ति उपसंहारोपि एवमेव अस्ति सः उपसंहारः ऋग्वेदेपि समानः अथर्ववेदेपि समानः
युञ्जन्तस्य काम केतुं कृण्वन् अपेक्षसे अकेतवे केशो मर्या अपेक्षसे इति तत्र मर्याः इति तत्रापि बहुवचनपदम् अस्ति परन्तु तदपेक्षया मुख्यं किम् इत्युक्तौ समुषद्भिरजायथाः इति इदमेव तत्र ऋग्वेदेपि अस्माभिः तत्र पठितुं शक्यते समुषद्भिरजायथाः अत्रापि इन्द्रः एव प्रतिपाद्यः इन्द्रः परब्रह्म वा तत्र परब्रह्मरूपः इन्द्रः प्रतिपाद्यः परन्तु अत्र समुषद्भिः अजायथाः इति तत्र स्वकीयैः सामर्थ्यैः सह त्वं प्रकाशितः अभूः इत्येवं रीत्या अत्रापि समुषद्भिः इति अत्रापि बहुवचनम् एवञ्च उपक्रमः अस्ति उपसंहारः अस्ति अभ्यासः अपि अस्ति इदानीं तत्र इन्द्रस्य पौंस्यानि इति तत्रापि बहुवचनं युञ्जन्ति इत्यत्र बहुवचनं युञ्जन्त्यस्य इत्यत्र बहुवचनं समुषद्भिरित्यत्र बहुवचनम् एवमेव आदः स्वधामनु पुनर्गर्भत्वमेरिरे दधानानाम यज्ञम् इत्यत्रापि बहुवचनमस्ति अत्रापि मरुद्गणः इति तत्र यद्यपि अनुक्रमणिकायाम् उक्तं तथापि अत्र पुनः ये परमात्मनः तत्र सामर्थ्यविशेषाः इन्द्रस्य सामर्थ्यविशेषाः सन्ति यानि इन्द्रस्य तत्र पौंस्यानि सन्ति तान्येव पुनः गूढत्वमेरिरे इत्यर्थः अत्रापि स्वीकरणीयः एवमेव अग्रेपि गुहाचिदिन्द्रवह्निभिः इत्यत्रापि बहुवचनमस्ति इत्यादिरीत्या उपक्रम उपसंहारौ एवम् अभ्यासः अपि अस्ति अपूर्वतापि अत्र प्रतिपाद्यते इत्यादिरीत्या अन्यान्यपि तात्पर्यलिङ्गानि अत्र अस्माभिः तत्र योजयितुं शक्यते इति मदीयः तत्र आशयः अस्ति अस्माकं तत्र तात्पर्यं तावत् वस्तुतत्त्वविचारणे एवं रीत्या दृश्यमाने सति अयं क्लेशः न स्यात् इति मदीयं तत्र वक्तव्यम् अहं तत्र समापयामि ततः प्राक् इदानीं मया वक्तव्यम् इत्युक्तौ इदानीम् एतदर्थम् इदं सिद्धं न सिद्धं कृतमस्ति किन्तु ततः प्राक् यदा मया यथा अभिनववेदभाष्ये मीमांसान्यायानाम् उपयोगः आचार्य स्वरः न श्रूयते आचार्य न श्रूयते हरि ओम् आचार्य न श्रूयते हरि ओम् पाण्डुरङ्गे आचार्य इदानीं श्रूयते इति मन्ये श्रूयते तत्र मध्ये अनेकानि वाक्यानि भग्नानि आसन् वा इति अहं न जाने यावन्ति भग्नानि आसन् तानि विद्वद्भिः पूरणीयानि परन्तु अभिनववेदभाष्यमिति मदीयं वेदभाष्यमिति न मया तु वेदभाष्यं तत्र किमपि लेखनीयमिति मम सम्प्रदायः मम सङ्कल्पः अस्त्येव परन्तु येन केनापि लिख्यते चेदपि तत्र मंत्राणां व्याख्याने एवं तत्र सर्वेषां विचारणेन अर्थः लेखनीयः इति मम अभिप्रायः विद्वत्सु निवेदितः अस्ति तत्र सर्वे इदं तत्र स्वीकर्तुम् अर्हन्ति इति मम आशयः श्रद्धया भवन्तः श्रुतवन्तः अहं तत्र सर्वान् प्रणम्य विरमामि इदानीमेव समयः अतिक्रान्तः क्षम्यताम् अन्येषाम् आरम्भः कर्तुं शक्यते धन्यवादः एतावन्तं कालम् आचार्याः VNK पाण्डुरङ्गे महोदयाः अभिनववेदभाष्ये मीमांसान्यायानाम् उपयोगः इति विषयम् उपस्थापितवन्तः प्रश्नाः सन्ति चेत् प्रष्टुमर्हन्ति स्वयं नमस्ते महाभागाः नमस्ते महाभागाः मम नाम कृष्णभट्टः तत्र प्रतिपाद्यमान स्तुतीनां विषये तत्र मम सन्देहः वर्तते विग्रहादिपञ्चकम् अस्माभिः मीमांसकैः नाङ्गीक्रियते
किन्तु तत्र स एव विचारः प्रतिपाद्यते कथं तत्र समन्वयः अत्र अयं तत्र भवद्भिः अयं पृष्टः अयं महान् विषयः अस्ति। विग्रहादिकं न स्वीक्रियते इति वदतां मीमांसकानां मते एतेषां सर्वेषां मन्त्राणामेव अर्थवादित्वप्राप्तिः इत्यादि अयं विषयः अस्ति। तत्र अस्मिन् विषये पुनः सभान्तरे अहं वाक्यार्थम् उपस्थापयामि, तत्र विग्रहादिपञ्चकं स्वीकरणीयं वा न वा इति। तद्विषये विस्तरेण चर्चा करणीया स्यात् अस्माभिः। अस्तु, धन्यवादः। अन्ये प्रश्नाः सन्ति वा? अस्तु तर्हि आचार्येभ्यः पाण्डुरङ्गिवर्येभ्यः धन्यवादान् समर्पयामि। आचार्येभ्यः पाण्डुरङ्गिमहोदयेभ्यः धन्यवादान् समर्पयामि। अधुना अहम् आचार्यान् चक्रवर्ती रामचन्द्रन् महाभागान् सम्प्रार्थये चोदनासूत्रार्थ विमर्शः इति विचारम् उपस्थापयन्तु इति। एते महाराज संस्कृत महाविद्यालयः मैसूरु अत्र मीमांसा विभागे प्राध्यापकाः सन्ति। तान् अहं सम्प्रार्थये स्वविषयम् उपस्थापयन्तु इति। विशुद्ध विज्ञान घन स्वरूपम विज्ञान विश्वानन बद्ध दीक्षम दयानिधिं देहभृतां शरण्यं देवं हयग्रीवमहं प्रपद्ये। श्रूयते वा? श्रूयते श्रूयते आचार्य। नमोस्तु जैमिन्युपवर्ष शबरस्वामी कुमारिलादिभ्यो मीमांसा प्रवर्तकेभ्यो अस्मद्गुरुभ्यो महद्भ्यः। इदानीं चोदना सूत्रार्थ विमर्शः इति विषयमधिकृत्य यथामति प्रस्तूयते मया। तथा मत्वर्थलक्षणा इति अपि च सोमेन यजेत इत्यत्र गुणविधित्वात् यागोद्देशेन सोममात्रविधानात् न वा वाक्यभेदः इति पूर्वपक्षः। इति चेत् अत्र उच्यते एवं वक्तुं न शक्यते। यद्यपि सोमेन यजेत इत्येतद् वाक्यविहितं यागम् अनूद्य ज्योतिष्टोमेन स्वर्गकाम इत्यत्र केवलमधिकारबोधनात् न अयं वाक्यभेददोषः। ज्योतिष्टोमवाक्ये कर्मस्वरूपे तस्य च फलसम्बन्धे विधीयमाने गौरवलक्षण वाक्यभेदो विद्यत एव। उद्भिदा यजेत इत्यत्र तु वचनान्तराभावेन गत्यन्तराभावाच्च तदाश्रयणं वरं तदाश्रयणं युक्तम्। अस्तु, सोमेन यजेत इत्यत्र उत्पत्तिविधित्वे यद्यपि मत्वर्थलक्षणा स्यादेव तर्हि वाक्यभेदः न भवति इति चेत् लक्षणा तावत् पदगतदोषः, वाक्यभेदस्तु वाक्यगतदोषः। अत्र तस्मात् गुणे त्वन्यायकल्पना इति न्यायात् पदवाक्यदोषयोर्मध्ये पद एव दोषकल्पनायाः उचितत्वात् तदङ्गीक्रियते, पदगतदोषः एव अङ्गीक्रियते। तस्मात् सोमेन यजेत इत्यत्र रूपवति वाक्ये कर्मोत्पत्तिविधाने स्वीक्रियमाणे न किञ्चित् दूषणम्। अतः सोमेन यजेत इत्ययमेव उत्पत्तिविधिरिति युक्तम् इत्युक्त्वा विरमामि। धन्यवादाः। मया किञ्चिदेव उक्तं। यदि प्रश्नाः सन्ति चेत् विद्वांसः अध्यक्षाः आचार्याः एव प्रमाणम्। धन्यवादाः। धन्यवादाः। प्रश्नाः सन्ति चेत्
प्रष्टुमर्हन्ति स्वयं अन्म्यूट् कृत्वा पृच्छन्तु। इदानीं सोमेन जयेत इत्ययम् उत्पत्तिविधिः इत्युक्तं किञ्चन वाक्यं श्रूयते वसन्ते वसन्ते ज्योतिषा जयेत इति श्रूयते। अस्य वाक्यस्य का गतिः? अत्र उत्पत्तिविधित्वं वा अथवा प्रयोगविधित्वं वा कः विधिः इति प्रश्नः। सुब्राय भट्टाः अन्म्यूट् कुर्वन्तु। तत्र इदानीं श्रूयते खलु? श्रूयते। श्रूयते। तत्र वसन्ते वसन्ते इति वीप्सा श्रूयते खलु? सत्यम्। अतः तेन नित्यत्वमात्रं बोध्यते। तत्र इदानीं सोमेन यजेत इति तस्य उत्पत्तिवाक्यत्वं। सोमयागस्य नाम ज्योतिष्ठोमस्य उत्पत्तिविधिः सोमेन यजेत इति। किन्तु तावता तस्य नित्यत्वं न बोध्यते। वसन्ते वसन्ते ज्योतिषा यजेत इत्यनेन उत्पत्तिवाक्यविहितस्य ज्योतिष्ठोमस्य नाम सोमयागस्य नित्यत्वमात्रं तत्र बोध्यते तावदेव। अतः अयं गुणविधिः इति वक्तव्यं भवति। नित्यत्वं नाम गुणः। कुतः इत्युक्तौ मीमांसकैः नित्यत्वबोधकानि कानिचन गमकानि अङ्गीकृतानि। यथा अहरः सन्ध्यामुपासीत इत्यत्र अहरः पदसमभिव्याहारात् सन्ध्यायाः नित्यत्वं। यावज्जीवमग्निहोत्रं जुहोति इत्यत्र यावज्जीवपदसमभिव्याहारात् अग्निहोत्रस्य नित्यत्वम्। एवमेव वीप्सापदश्रवणात् वसन्ते वसन्ते तस्य नित्यत्वम् इति। अतः उत्पत्तिविधिः सोमेन यजेत इत्येव। किन्तु तस्य नित्यत्वबोधकविधिः कः? नित्यत्वं कथं गम्यते इत्युक्तौ वसन्ते वसन्ते इति वचने। सत्यं सत्यं समीचीनं समीचीनम्। एवं भवति सुब्राय भट्टैः उक्तरीत्या सोमेन यजेत इति विशिष्टविधिः उत्पत्तिविधिः। तस्य उत्पन्नस्य यागस्य फलसम्बन्धः अधिकारवाक्येन क्रियते। वसन्तवाक्येन तु नित्यत्वं बोध्यते। दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत यावज्जीवं दर्शपूर्णमासाभ्यां यजेत इति वाक्यद्वयमस्ति किल? तद्वत्। सत्यं सत्यं समीचीनम्। यदि इदं वाक्यं न स्यात् तर्हि ज्योतिष्ठोमेन स्वर्गकामो यजेत इति अधिकारविधिना सोमयागस्य काम्यत्वमात्रं बोध्यते। काम्यत्वमात्रं सिद्ध्यति। तदेव संयोगपृथक्त्वन्यायः इति उच्यते। संयोगो नाम विधिवाक्यसम्बन्धः। विधिवाक्यसम्बन्धः भेदेन एक एव यागः काम्योऽपि भवति नित्योऽपि भवति। नित्योऽपि भवति। सत्यम्। एकस्य तु उभयत्वे संयोगपृथक्त्वं। एकस्य उभयत्वे संयोगपृथक्त्वं। सत्यं समीचीनम्। नमस्ते महाभागाः। आचार्याः एकः प्रश्नः। पृच्छन्तु। अहं श्रुतिप्रियः। अत्र वाक्यद्वयं वर्तते इत्यतः उभयमपि अधिकारविधिः इति वक्तुं शक्यते वा आचार्याः? तत्र सोमेन यजेत इति उत्पत्तिवाक्यं, ततः पश्चात् ज्योतिष्ठोमेन स्वर्गकामो यजेत इत्यनेन फलोद्देशेन यागः विधीयते, तथा च फलविशेषसम्बन्धः बोध्यते इति अधिकारविधिः। तथैव नित्य इदञ्च काम्यमिति अवगम्यते अनेन वाक्येन। नित्यज्योतिष्ठोमबोधकवाक्यं चेत् सोऽपि अधिकारः इति वक्तुं शक्यते वा इति? अर्थात् फलं नाम तत्रापि अस्माभिः पापक्षयरूपं फलम् अङ्गीक्रियते। तत्र नित्यत्वमात्रं बोध्यते अनेन। अतः अधिकारद्वयम् इति न। नित्यकर्मणां किं फलम् इति अनन्तरं विचार्यमाणे नित्यकर्मणां फलं तु पापक्षयः इति अनन्तरकालिकः विचारः। केवलं आनुषङ्गिकं फलं पापक्षयः। इदानीं आनुषङ्गिकं फलं तत्र
श्रुतिप्रिय महोदयः आचार्य षष्ठाध्याये आरम्भे तत्र फलकामना प्रयुक्त इति अत्र इदम् अधिकारलक्षणम् उक्तम् आम् तत्र फलसम्बन्धः उक्तः आम् फलसम्बन्धरहिते नित्यवाक्ये अधिकारविधित्वं वक्तुं न शक्यते इति मम भाति तत्र नित्यकर्मणां फलं किम् इति अनन्तरविचारः प्रथमतः इदं कर्म नित्यम् उत काम्यम् इति जिज्ञासा खलु अतः काम्यम् इत्यत्र तु ज्योतिष्ठोमेन स्वर्गकामो जयेत इति अनेन अधिकारविधिना बोध्यते तत्र विचार एव नास्ति किन्तु इदं नित्यं कर्म इत्यत्र इदं गमकम् अतः अधिकारविधिः इति वक्तुं न शक्यते कुतः अधिकारो नाम फलसम्बन्धः अतः अयं विभाग एव अन्यः प्रकारान्तरेण विभागः नित्यं कर्म काम्यं कर्म नैमित्तिकं कर्म इति अयं विभागः प्रकारान्तरेण किन्तु नित्यकर्मणां तु पापक्षयः इति मीमांसकसिद्धान्तः अयं समीचीनः तत्र विचारः नास्ति किन्तु अधिकारविधिद्वयम् इति न यदि अधिकारविधिः अङ्गीक्रियते तर्हि काम्यं कर्म इत्येव स्यात् अतः वसन्ते वसन्ते ज्योतिषा इत्यस्य केवलं नित्यत्वगमकं वचनं नाम गुणविधिः इत्येव वक्तव्यं तात्पर्यतः आचार्य तथा सति एकैकस्मै कामाय इति वाक्यान्तरम् अधिकारविधिर्भवितुम् अर्हति वा तत्र तु तत्तु भवति यतः फलविशेषसम्बन्धबोधकः फलविषय अधिकारविधिः इत्युक्तौ तस्यैव अनुवादः विशेषवचनम् इत्यर्थः यथा वा एकैकस्मै कामाय अन्ये यज्ञकृतवः आक्रियन्ते सर्वेभ्यो दर्शपूर्णमासौ सर्वेभ्यो ज्योतिष्ठोमः इति अयम् अधिकारविधिः वक्तुं शक्यते कुतः सर्वेभ्यः कामेभ्यः इति कामपदसमभिव्याहारात् अयं फलसम्बन्धबोधकः विधिः अथवा फलविशेषसम्बन्धबोधकः विधिः इति कृत्वा तस्य अधिकारविधिः इति वक्तुं शक्यते तर्हि सार्वकाम्यवाक्येनैव स्वर्गस्यापि सर्वपदान्तर्गतत्वात् स्वर्गस्यापि बोधः भवति खलु इत्युक्तौ ज्योतिष्ठोमेन स्वर्गकामो अजेत इति वाक्यस्य पृथक् श्रवणात् स्वर्गव्यतिरिक्त सर्वफलबोधकत्वं सर्वपदेन अङ्गीक्रियते इति विचारः तत्र चतुर्थाध्याये विचारितः खलु एवमाचार्य नमस्ते महाभागाः मम नाम श्रीकृष्णभट्टः मम प्रश्नद्वयं वर्तते एकः प्रश्नः इदानीं सोमेन यजेत इत्यत्र विशिष्टविधिः वर्तते सोमवता यागेन इष्टं भावयेत् इति इदानीं तत्र विशिष्टं शुद्धा नातिरिच्यते इति उच्यते किल इदानीं विशिष्टविधौ तस्यैव द्वितीयं स्थानं भवति इदानीम् एवं चेत् सोमेन यजेत इत्यत्र क्षम्यतां ज्योतिष्ठोमेन स्वर्गकामो यजेत इत्यत्र अधिकारविधित्वम् अङ्गीक्रियते किल तत्र अत्र कर्ममात्रविधानं कृत्वा सोमेन यजेत ज्योतिष्ठोमेन स्वर्गकामो यजेत इत्यत्र अधिकारविधित्वम् एवं द्रव्यविधानम् उभयमपि शक्यते वा सौर्यं चरुं निर्वपेत् ब्रह्मवर्चसकामः इत्यादौ यथा अङ्गीकृतं तथा भवता मुखं प्रदर्शयतु श्रीकृष्णभट्टाः भवता मुखं प्रदर्शयन्तु क्षम्यताम् इदानीं मम अहं याने अस्मि अतः मुखं अस्तु इदानीं तु मुखं तु दृष्टं याने सन्ति चेदपि मुखं तु द्रष्टुं शक्यते खलु अस्तु अस्तु चिन्ता अस्माकम् उत्साहेन पृष्टः अन्यथा द्वितीयः प्रश्नः एकस्य समाधानं कथ्यते अनन्तरं द्वितीयं प्रश्नं पृच्छन्तु अस्तु प्रथमतः शुद्ध विशिष्टं शुद्धान् नातिरिच्यते इति अयं नियमः मीमांसकानां न किन्तु नैयायिकानां नियमः अतः अयं प्रश्नः अत्र सङ्गत एव न भवति इति किमपि वक्तुं न शक्यते अपि च भवदुक्तरीत्या यत्र प्रकरणे उत्पत्तिविधिर्नास्ति केवलम् एक एव विधिः श्रूयते तादृशस्थले तस्यैव उत्पत्तिविधित्वं तस्यैव अधिकारविधित्वम् इति मीमांसकैः यद्यपि अङ्गीकृतम् उद्भिदायजेत पशुकामः इत्यादौ तत्र उत्पत्तिविध्यन्तरं नास्ति प्रकृते तु सोमेन यजेत इति सोमप्रकरणे उत्पत्तिविधिरपि श्रूयते एवं ज्योतिष्ठोमेन स्वर्गकामो जयेत इति अधिकारविधिरपि श्रूयते इति कृत्वा तादृशकल्पनाप्रयुक्तं गौरवं तु नापेक्षितम्
स्वरसतः एव अन्वयः सिद्ध्यति इति प्रथमप्रश्नस्य समाधानम्। धन्यवादः महोदय। इदानीं षड्विधिप्रकाराः अस्माभिः अङ्गीकृताः। सत्यं सत्यम्। एवञ्च मम द्वितीयः प्रश्नः एवं जिज्ञासया पृच्छामि। इदानीं समाधानं जातं खलु? समाधानं लब्धं। चोदनालक्षणोऽर्थो धर्मः इत्यत्र अस्माभिः अर्थात् अधर्मोऽपि लक्ष्यते इति प्रतिपाद्यते। भाष्ये एव सा विचारः प्रतिपादितः। इदानीम् एवं रूपेण सोमेन यजेत इत्यत्रापि यागं वा द्रव्यं वा एकं यागस्यैव विधानं कृत्वा द्रव्यम् अर्थतो लभ्यते, द्रव्याभावे यागस्य निष्पत्तिः न भवति इति कृत्वा तथा वक्तुं शक्यते वा? यद्यपि शक्यते, किन्तु यदि तादृशं वचनं नास्ति, यतः द्रव्यं विना यागः न सम्भवति। कुतः? देवतोद्देशेन द्रव्यत्यागः यागः खलु। किन्तु इदमेव द्रव्यम् इति वक्तुं न शक्यते। यत्किञ्चित् द्रव्यम् आक्षिपति। यदि भवदुक्तरीत्या यदि एवम् अङ्गीक्रियते तर्हि यत्किञ्चित् द्रव्यं तदानीम् आक्षेप्तुं शक्नोति। किन्तु सन्निधानात् इति तदानीं किमपि प्रमाणान्तरं वक्तव्यं। तदानीं श्रुत्यपेक्षया इदानीं प्रकरणं प्रमाणम् इति वक्तव्यं। सन्निधानं नाम प्रकरणम् इति वक्तव्यं। तदानीम् एतत् श्रुतिवाक्यं प्रकरणापेक्षया श्रुतेः प्राबल्यात् तदानीं तस्य तु अन्वयः एव न सम्भवति खलु। धन्योऽस्मि। अस्तु, धन्यवादाः। सोमेन यजेत इति विषयमुपस्थापितवद्भ्यः विद्वद्भ्यः मंजुनाथभट्ट महोदयेभ्यः धन्यवादान् समर्पयामि। अधुना अहं सम्प्रार्थये श्रुतिप्रिय महाभागान्। एते तु वेदविज्ञानशोधसंस्थानं चन्नेनहಳ್ಳಿ अत्र उपन्यासकाः सन्ति। प्रकरणप्रमाणनिरूपणम् इति विषयम् उपस्थापयन्तु इति तान् सम्प्रार्थये। श्रीगुरुभ्यो नमः। विश्वेश्वरं नमस्कृत्य खण्डदेवस्ततां मदे तनुते तत्प्रसादेन संकीर्तनं। हरि ओं। न श्रूयते? अत्रापि न श्रूयते खलु? श्रुतिप्रिय महाभाग इदानीं श्रूयते आचार्य? इदानीं श्रूयते। श्रूयते। अत्र तृतीयाध्याये तृतीयपादे चतुर्थम् अधिकरणं प्रकरणप्रमाणविनियोगाधिकरणं, प्रकरणप्रमाणेन विनियोगः इति अधिकरणं। तत्र विषयत्रयं प्रायेण निरूप्यते। प्रकरणप्रमाणस्वरूपं तथा च प्रकरणप्रमाणेन विनियोगः कथमिति, पुनश्च प्रकरणप्रमाणेन विनियोगः कस्य भवति इति। एवं द्वित्राः विषयाः ग्रन्थकारेण निरूपिताः। तत्र खण्डदेवाचार्य प्रभृति कैश्चित् प्राचीनैरपि एवं विषयः निरूपितः। तत्र इतः प्राक् प्रथमपादे द्वितीयपादे च तृतीयाध्याये एवं तृतीयेऽपि पादे अधिकरणत्रयं यावत् त्रीणि प्रमाणानि समाप्तानि निरूपितानि। श्रुतिः, लिङ्गं, वाक्यमिति। तत्र च प्रमाणनिरूपणं यद्यपि प्रथमस्य अध्यायस्य विषयः, तथापि अत्र तृतीयाध्याये अन्यानि कानिचन प्रमाणानि निरूप्यमाणानि सन्ति। धर्मे प्रमाणानि पूर्वमुक्तानि प्रथमे अध्याये। ततः पश्चात् कर्मभेदः, भावार्थाधिकरणे तु धात्वर्थः करणं भवति इत्युक्तं, फलं प्रति धात्वर्थः करणमिति। ततः पश्चात् करणस्य कथं तत्र कर्मणां परस्परं भेदोऽस्ति वा न वा इत्येवं विचारः तत्र प्रस्तुतः द्वितीये अध्याये। तथा सति कर्मणां भेदे अवगते इतः परं
कस्य कर्मणः इतरकर्मणा सह सम्बन्धो वर्तते इत्यादि व्यवस्थापनीयं वर्तते। तथा सति कस्मिंश्चित् प्रकरणे वा अथवा शब्दतः वा इदम् अवगम्यते एकं कर्म इतरेण कर्मणा सह सम्बद्धमिति। तद् तृतीये अध्याये निरूप्यते। तत्र च सम्बन्धविशेषः अङ्गत्वम् इति अङ्गाङ्गिभावः इति वा उच्यते, अङ्गत्वम् अङ्गित्वम् इति वा। तत्र एकम् अङ्गं भवति इतरत् अङ्गी। तत्र इदानीम् अवगतानां कर्मणां परस्परं भेदे ज्ञाते इदानीम् एकस्य कर्मणः इतरत् अङ्गं कथम् इति ज्ञातुं तत् प्रमाणानि अपेक्षितानि भवन्ति। वस्तुतः तत्र एकादशे अध्याये विधित्रयस्वरूपमुक्तं। प्रथमे अध्याये विधेः विधित्वेन रूपेण विधया वेदस्य प्रामाण्यमुक्तं। वेदः पञ्चधा विभक्तः, तत्र विधिरिति एकः विभागः, तत्र च अज्ञातमर्थं ज्ञापयति इत्यादि प्रथमाध्याये प्रथमपादे तत् प्रामाण्यस्वरूपम् उक्तं। तथापि विधेयः कश्चन विभागः क्रियते। उत्पत्तिविधिः, विनियोगविधिः, प्रयोगविधिरिति तत्तत् अनुकूलगुणम् आदाय उत्पत्त्यन्वयगुणः, विनियोगान्वयगुणः, प्रयोगान्वयगुणः इति गुणविशेषमादाय तत्र विभागः कृतः। प्रकृते च विनियोगविधेः अङ्गाङ्गिभावबोधकस्य सहकारीणि इमानि प्रमाणानि अत्र निरूप्यन्ते। तत्रापि अङ्गत्वस्वरूपं तृतीयाध्यायारम्भे उक्तं। तद्घटकीभूतम्, अङ्गत्वघटकीभूतं परोद्देश्यत्वं कृतिकारकत्वमिति अनयोर्मध्ये अन्यतरद्वा केनचित् शब्देन उच्यते चेत्, प्राधान्येन उच्यते चेत् सः शब्दः श्रुतिरित्युच्यते। तत्र व्रीहिभिर्यजेत इत्यादौ तृतीया विभक्तिर्वर्तते। तृतीया विभक्तिः कारकत्वं बोधयति इत्यतः, करणत्वं बोधयति इत्यतः अङ्गत्वे इदं प्रमाणं भवति। एवं द्वितीया विभक्तिः क्वचित् प्रमाणं भवति, व्रीहीन् प्रोक्षति इत्यादौ। प्राधान्येन अङ्गत्व अर्थात् कारकत्वबोधकश्रुतेरेव प्राधान्यं स्वीक्रियते। अन्यत्र गौणीश्रुतिः इत्यादि व्यवहारो वर्तते। क्वचित् तद्धितश्रुतिः भवति, क्वचित् षष्ठीविभक्तेः अपि गौणश्रुतित्वं व्यवहरन्ति। कैश्चित् श्रुतित्वम् एव नाङ्गीक्रियते। किन्तु तत्र श्रौतविनियोगः उक्तः। इतः परं प्राधान्येन वाचकः शब्दः तत्र परोद्देश्यत्वस्य कृतिकारकत्वस्य इति उभयोः प्राधान्येन वाचकः शब्दः यदि वर्तते सः शब्दः श्रुतिरिति उच्यते। ततः पश्चात् क्वचित् शब्दो न भवति, तथापि पदार्थस्य पदस्य वा सामर्थ्यम् आदाय अङ्गाङ्गिभावः कयोश्चिदुच्यते। तत्र लिङ्गं प्रमाणम्। पदार्थस्य सामर्थ्यम् अनुसृत्य एतस्य अर्थस्य एतत् सम्पादनसामर्थ्यम्, एतद् उपकारसामर्थ्यं वर्तते इति ज्ञात्वा तयोरङ्गाङ्गिभावः सम्पाद्यते। पदस्य वा अर्थात् मन्त्राणां विनियोगः भवति। मन्त्रघटकीभूतं कमपि किञ्चित् पदमादाय तदर्थे एतद्विनियोगः अथवा तदर्थसम्बन्धिनि कस्मिंश्चित् अर्थे क्रियायां वा विनियोगो भवति मन्त्रस्य इति व्यवस्था कृता। तर्हि लिङ्गप्रमाणेनापि विनियोगः निरूपितः। तत्र विशेषविचारोऽपि वर्तते, मुख्यार्थे वा गौणार्थे वा इत्यादि। इतः परं पदार्थानां सामर्थ्यं न ज्ञातं चेदपि एकवाक्योपात्तत्वात् तयोः अङ्गबोधकस्य शब्दस्य अङ्गिबोधकस्य शब्दस्य च एकवाक्योपात्तत्वात् कश्चित् सम्बन्धः प्रतीयते, स च अङ्गत्वरूपः इति कल्प्यते। ततश्च तद् वाक्यं प्रमाणं भवति। अङ्गत्वघटकीभूत परोद्देश्यत्वकृतिकारकत्व अन्यतरपदार्थकल्पनानुकूल श्रुतपदसन्निधिः इति अङ्गबोधकस्य शब्दस्य अङ्गिबोधकस्य च शब्दस्य सन्निधिर्वर्तते। एकवाक्योपात्तत्वं वर्तते इत्यतः सन्निधिरूपं तत्र वाक्यं प्रमाणं भवति। ततः पश्चात् तत्र उदाहरणं भवति उच्चैः ऋचा क्रियते इत्येवं। तत्र वस्तुतः उच्चैः
ऋचा इत्यादि तृतीया विभक्तिर्वर्तते। एवम् अव्ययानामपि अव्ययेभ्यः अपि विभक्तयः भवन्ति, किन्तु स्पष्टतया उद्देश्यत्वं कारकत्वं करणत्वादि बोधकं पदं तत्र न श्रूयते इत्यतः तत्र श्रुतित्वव्यवहारो नास्ति, अतः वाक्यप्रमाणेन विनियोगः इति। एवं क्वचित् गौणश्रुतिः यत्र भाति तत्र वाक्यविनियोगोऽपि अङ्गीक्रियते कैश्चित्, तत्र प्रथमे पादे निरूपितं श्रुतिप्रमाणनिरूपणावसरे। एवम् एकवाक्योपात्तत्वात् तयोः पर्णमयी जुहुर्भवति इत्यादावपि जुहूमुद्दिश्य पर्णता विधीयते। यद्यपि जुहूः पर्णमयी इति प्रथमा विभक्ति श्रूयते, करणत्वं साध्यत्वं वा न प्रथमा विभक्तेः वाच्यः अर्थः। अतः प्राधान्येन वाचकशब्दो न अयं। योग्यतापि पर्णतां विना इदं सम्पादयितुं शक्यते। जुहूरूपं किं पात्र जुहूरूपः पात्रविशेषः सम्पादयितुं शक्यते पर्णतां विनापि इत्यतः इदमपि न योग्यतयापि नावगम्यते। अतः एकवाक्योपात्तत्वात् तयोः अङ्गाङ्गिभावः कल्प्यते। एकवाक्योपात्तत्वं क्वचिन्न भवति, तादृशस्थानं किञ्चिदादाय अत्र निरूप्यते। तत्र एकप्रकरणे श्रुतम् अधिकारः इति किञ्चित् वक्तुम् इति विभागो भवति। अथ दर्शपूर्णमासौ व्याख्यास्यामः इति वा, दर्शपूर्णमा अथादिशब्दश्रवणेन दर्शपूर्णमास प्रकरणम् आरभ्यते इति उक्त्वा ततः पश्चात् एतावत्पर्यन्तम् अस्य प्रकरणम् इति व्यवस्था भवति, अधिकारः इति व्यवस्था काचन भवति। तथा सति तावत्पर्यन्तं ये श्रुताः तेषां कश्चन सम्बन्धः परस्परं वर्तते अथवा प्रधानेन सह वर्तते इत्यवगम्यते। तर्हि प्रधानस्य प्रकरणे उदाहरणार्थं दर्शपूर्णमासप्रकरणे समिधो यजति इत्यादीनि वाक्यानि पठितानि। तत्र दर्शपूर्णमासयोः आकाङ्क्षा वर्तते इति कर्तव्यताकाङ्क्षा, समिधादीनामपि साध्याकाङ्क्षा वर्तते इत्येवम् आदाय उभयोः आकाङ्क्षया अत्र अङ्गाङ्गिभावः अनयोः सम्पाद्यते। तर्हि अत्र कथं अत्र विनियोगः इति निरूपयामि। यद्यपि किं समिधादीनां करणत्वेन अन्वयो भवितुं नार्हति, धात्वर्थस्य एव करणत्वं, तत्र च आग्नेयादेः करणत्वम् अवगतम् इत्यतः करणान्तर आकाङ्क्षा नास्ति इत्यतः समिधादेः करणत्वेन आकाङ्क्षा भवितुम् अन्वयः भवितुं नार्हति। एवं साध्यत्वमपि न सम्भवति। साध्यत्वं च दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति वाक्येन उपात्तस्य स्वर्गस्यैव भवति। तथा सति कया विधया समिधादीनाम् अत्र अन्वयः अत्र वाक्यार्थे योजनं कर्तव्यम् इति चेत् इति कर्तव्यताकाङ्क्षा इति काचन भवति। तत्र द्वितीये अध्याये अपूर्वाधिकरणनिरूपणावसरे ग्रन्थकृद्भिः किञ्चिदुक्तम्। आरादुपकारकाणाम् अङ्गानां कुत्र विनियोगः इति विचारः। तत्र धात्वर्थे योग्यता सम्पाद्यते इति केषाञ्चित् तत्र आरादुपकारकाणां सन्निपत्योपकारकाणां सर्वविधानामपि अङ्गानां कुत्र विनियोगः इति विचारः तत्र कृतः, प्रगता अपेक्षितः उच्यते। सन्निपत्योपकारकाणाम् आरादुपकारकाणाञ्च कथं उपकारः धात्वर्थे योग्यतासम्पादकत्वेन अथवा अपूर्वे योग्यतासम्पादकत्वेन इति व्यवस्थापितं। तत्र धात्वर्थस्य भावार्थाधिकरणेन फलसाधनत्वम् अवगतं चेदपि करणस्य व्यापारानाविष्टस्य फलजनकत्वं न स्यात् इत्यतः कश्चन व्यापारः अपेक्षते अथवा करणनिष्ठा योग्यता अपेक्षते। कदाचित् क्रियारूपस्य क्रियायाः क्रियान्तरापेक्षा व्यापारापेक्षा न स्यात्, किन्तु तत्र योग्यता सम्पादनीया इति अयोग्यस्य दण्डस्य
घटादिजनकत्वं न संभवेत् अथवा भ्रमणादिक्रियारहितस्य दण्डस्य घटजनकत्वं न संभवति। अतः अनाविष्टस्य करणत्वं न संभवति इत्यादाय व्यापारः कश्चन वक्तव्यो भवति द्रव्यस्य चेत् क्रियायाः क्रियान्तरापेक्षा न स्यात् किन्तु तस्याः क्रियायाः फलजननयोग्यता अपेक्षिता। दर्शपूर्णमासयोः तादृशी योग्यता अस्ति वा न वा इति प्रमाणान्तरेण अवगन्तुं न शक्यते। यस्मात् इमानि वाक्यानि तत्र पठितानि तेन किञ्चित् कल्पयितुं शक्यं यस्मादिमानि वाक्यानि एतत् प्रकरणे पठितानि तस्मात् एतद्वाक्यबोध्यस्य अर्थस्य एतत् यागेन सह सम्बन्धो वर्तते तथा च यागनिष्ठयोग्यतासम्पादकत्वं वक्तुं शक्यं। यागजन्य अपूर्वनिष्ठयोग्यतासम्पादकत्वं वा तत्र सम्पादयितुं शक्यते इति व्यवस्थाप्यते। धात्वर्थनिष्ठयोग्यतासम्पादकत्वेन तत्र अशक्तस्य धात्वर्थस्य फलजनकत्वं न सम्भवति इत्यतः शक्तिः काचन सम्पाद्यते इति इयं व्यवस्था। दर्शपूर्णमासप्रकरणे पठितत्वात् दर्शपूर्णमासयोरेव अस्य विनियोगः अन्यत्र न भवति इत्येवं व्यवस्थाप्यते। तत्र प्रकरणप्रमाणस्य लक्षणं नोक्तं मया। तत्र लक्षणम् उक्त्वा पुनः समन्वयं करोमि। अस्य प्राचीनैः उभयाकाङ्क्षाप्रकरणम् अथवा आकाङ्क्षाप्रकरणम् इत्यादि निरूपितम्। उभयाकाङ्क्षाप्रकरणम् इति चेत् अत्र व्रीहि न वहन्ति इत्यादावपि व्रीहेः वैतुष्य आकाङ्क्षा वर्तते इत्यतः वैतुष्यसम्पादक उपकारक आकाङ्क्षा वर्तते इति अवघातः आकाङ्क्षते। एवञ्च विहितस्य अवघातस्य पुनः किं साध्यमित्याकाङ्क्षा अपि भवति इति तत्रापि प्रकरणप्रमाणं स्यात्। तथा सति एवं परिष्कारः कर्तव्यः भवति। उभयाकाङ्क्षा मात्रं न अथवा आकाङ्क्षा मात्रं न अपि तु इति कर्तव्यतात्वाकाङ्क्षा प्रकरणं भवति। तथा सति अत्र किं सन्निहितस्य फलवतः अनवगताङ्गताकपदार्थविषये इति कर्तव्यतात्वेन अपेक्षणम् आकाङ्क्षा एव अत्र प्रकरणप्रमाणमित्युच्यते। अत्र एकैकस्य दलस्य सार्थक्यम् अवगम्यते। सन्निहितत्वं नोक्तं चेत् ज्योतिष्ठोमाद्यङ्गत्वं स्यादिति अनवगताङ्गताकपदार्थविषये इति श्रुत्यादिभिः त्रिभिः श्रुतिलिङ्गवाक्यप्रमाणैः अविनियुक्तस्य अर्थस्य इति। एवं समिधो यजति इत्यादिवाक्येन उपात्तस्य यागस्य समिधादियागस्य दर्शपूर्णमासाङ्गत केनापि प्रमाणेन नावगत अथवा किञ्चित् प्रत्यपि अङ्गत्वं नावगतं श्रुत्यादिप्रमाणेन। इतोपि दर्शपूर्णमासयोः फलवत्वं वर्तते। दर्शपूर्णमासाभ्यां स्वर्गकामो यजेते इति वाक्येन फलवत्वम् अवगम्यते। सन्निहितत्वञ्च वर्तते। तत् प्रकरण एव पठितम् इत्यतः सन्निहितत्वं वर्तते। एवञ्च इति कर्तव्यतात्वेन आकाङ्क्षा अपि वर्तते दर्शपूर्णमासयोः कथं फलं साधनीयम् इत्याकाङ्क्षायां प्रयाजादीनां तत्र अङ्गत्वं लभ्यते इति प्रकरणप्रमाणेन विनियोगः अङ्गीक्रियते। तत्र अनवगत एवम् इदञ्च लक्षणं सूत्रेण लब्धम्। अतः सूत्रम् उक्त्वा विवृणोमि। असंयुक्तं प्रकरणात् इति कर्तव्यतार्थत्वादिति। तत्र असंयुक्तमिति शब्देन तत्र किं श्रुत्यादिप्रमाणसंयोगः उच्यते। अर्थात् श्रुतिलिङ्गवाक्यप्रमाणैः त्रिभिः प्रमाणैः न विनियुक्तम् इत्यर्थः। अतः अनवगताङ्गताकपदार्थविषये इति अयमंशः असंयुक्तमित्यनेन लब्धम्। इति कर्तव्यतार्थत्वादिति इति कर्तव्यतात्वेन आकाङ्क्षा वर्तते। इति कर्तव्यता का अथवा कथम् आवाभ्यां फलं सम्पादनीयमिति दर्शपूर्णमासयोराकाङ्क्षा। तादृश आकाङ्क्षायां तादृशी आकाङ्क्षा इति कर्तव्यता आकाङ्क्षा भवति। अतः इति कर्तव्यतार्थत्वात् इदं प्रकरणं प्रमाणं भवति इति। सन्निहितत्वं च लभ्यते एव। असन्निहितव्यावृत्त्यर्थं यत् प्रकरणे पठितं तन्मात्राङ्गता अवगम्यते। पश्चात्
इतराङ्गता अपेक्षिता चेत् क्वचित् अतिदेशादिना लब्धुं शक्यम्। एवं सिद्धरूपाणां पदार्थानां व्यावृत्त्यर्थम् इति कर्तव्यतात्वेन इत्यपि दलं निवेशितं। सिद्धस्य इति कर्तव्यतात्वेन अन्वयः न सम्भवति क्रियाम् अद्वारीकृत्य। एवञ्च फलवतः इत्युक्तं तत्र दर्शपूर्णमासप्रकरणे एव श्रुतस्य अङ्गान्तरस्य अथवा श्रुतम् अङ्गान्तरं प्रति प्रयाजादीनाम् अङ्गत्वं न स्यात्, उपहोमादीनाम् अङ्गत्वं न इष्टम्। अतः फलवतः इत्युक्तं यदि इदं दलं न स्यात् तथा सति किम् अनुयाजादीन् प्रत्यपि अङ्गत्वं स्यात्। तत्र अनुयाजादयः अपि दर्शपूर्णमासप्रकरणपठिताः, तान् प्रत्यपि अङ्गानि स्युः प्रयाजाः। अतः अनुयाजाद्यङ्गता व्यावृत्त्यर्थं फलवतः इत्युक्तम् अनुयाजादीनां फलवत्वं नास्ति इत्यतः तदङ्गता न आपद्यते। तर्हि दलानां सार्थक्यम् उक्तम्। इतः परं तत्र विनियोगः कथमिति चेत् समयः जातः इति मन्ये। एवमाचार्य समयः जातः। आचार्य समापयामि। समापयन्तु। 5:15 समापनीयमस्ति। एवं प्रकरणप्रमाणेन प्रयाजादीनां दर्शपूर्णमासाङ्गतावगम्यते इति उक्त्वा विरमामि। अस्तु। अधुना प्रकरणप्रमाणनिरूपणम् इति विषयम् उपस्थापितवद्भ्यः श्रुतिप्रिय महाभागेभ्यः धन्यवादान् समर्पयामि। कुलपति महाभागान् सम्प्रार्थये कुलपति सन्देशार्थम्। नमो नमः, नमस्कारः। अध्यक्षपादाः सुब्राय भट्ट महाभागाः आगताः अस्माकं प्रार्थनां पूरीकृत्य बहुकालात् बहु दशकेभ्यः ते मम परिचिताः। अनन्तरं तेषाम् अत्र आगमनेन वयम् अत्यन्तं तत्र आनन्दिताः। तत्र सभायाः अपि यशस्विता सञ्जाता। एवं अस्माकं कुलसचिवाः नानाशास्त्रेषु कृत भूरि परिश्रमाः अभिनववेदभाष्यानुसारेण तैः वाक्यार्थः कृतः वीरनारायणाचार्य पाण्डुरेड्डी महाशयैः तथा चक्रवर्ती रामचन्द्रन महाभागः मैसूर महाराज महाकलाशालायां मीमांसाशास्त्रस्य प्राध्यापकः वरीवर्ति। तत्र सुब्राय भट्टः अपि मैसूर कलाशालायामेव अधीतवन्तः। तदीयस्वरदाचार्याणां गणेश भट्टानां एते शिष्याः, तेषां सविधे एव चक्रवर्ती रामचन्द्रन् अनन्तरकाले अधीतवान् इति मया ज्ञायते। अनन्तरं मंजुनाथ अनन्तकृष्ण भट्टैः वेदापौरुषेयत्वविषये उक्तमस्ति। एवमेव मंजुनाथ भट्टैः वाक्यार्थः कृतः सोमेन यजेत इति विषये सम्यगेव कृतः। तैः तत्र विषयाणाम् आकलनं सम्यक् कृतम् अस्ति। श्रुतिप्रियः तत्र प्रकरणविषये वक्तुकामः श्रुतिविषये एव किञ्चित् अधिकं शास्त्रार्थं कृतवान्। तत् अत्यन्तम् उचितमपि आसीत्। तत्र श्रुतिप्रियस्य मीमांसाशास्त्रे दृढः परिचयः वर्तते, ममापि तस्य परिचयः वर्तते सम्यक्। अन्येपि बहवः अत्र श्रीकृष्णभट्टाः अन्ये श्रोतारः आसन् बहवः। सर्वेषां कृते विश्वविद्यालयस्य पक्षतः मम धन्यवादाः। विश्वविद्यालयीयाः केचन विश्वविद्यालयसम्बन्धिनः उभयेषां कृते मम धन्यवादाः। तत्र अस्मिन् दिने मया विलम्बेन आगतं, तदर्थं क्षमां प्रार्थये। तत्र किञ्चिदिव कार्यमासीत्, अस्मिन् दिने न स्थापनीयम् आसीत्, किञ्चित् अज्ञानेन स्थापितम्। इदानीं तत् पोस्ट्पोन् करणे किञ्चित् अनौचित्यं दृष्टम् आयोजकैः,
यथा आह्वानम् एकवारं कृतं चेत् अनन्तरं पोस्ट्पोन् क्रियते चेत् उचितं नास्ति इति कृत्वा, परन्तु सर्वैरपि महत्या श्रद्धया कार्यं निर्व्यूढं, विशिष्य अध्यक्षाः अस्माकं सुब्राय भट्टाः श्रीचरणानां सन्निधाने वर्तन्ते, तेषां कृते मम धन्यवादाः अधिकतया समाप्यन्ते, सर्वेषां कृते धन्यवादाः। इदानीम् अध्यक्षभाषणार्थं तान् प्रार्थये। ಮುಂಜಾನೆ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ನಡೆದಬೇಕು ಮೊಬೈಲ್ ಆನ್ ಮಾಡಿ ಮನೇಲಿ ಇಟ್ಟಿಕೆ कुलपति महाभागेभ्यः धन्यवादान् समर्पयामि। अधुना आचार्यान् सुब्रायभट्टमहाभागान् सम्प्रार्थये आध्यक्षीयवचसा अस्मान् तोषयन्तु इति। श्री गुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। विशुद्ध ज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्ति निमित्ताय नमः सोमार्धधारिणे। अयि मान्याः कर्नाटक संस्कृत विश्वविद्यालयस्य कुलपति पदम् अलङ्कुर्वाणाः आचार्याः विद्वांसः के देवनाथन् महोदयाः एवं ये च अद्यतन सत्रे मीमांसा शास्त्र संबद्ध विषयेषु वाक्यार्थम् उपस्थापितवन्तः विद्वांसः एवं कार्यक्रमस्य संचालकाः श्रीमन्तः रामकृष्णभट्टवर्याः एवं सर्वे च संस्कृत विश्वविद्यालयस्य पदाधिकारिणः एवं अत्र समाहिताः सर्वे च विद्वांसः। यद्यपि आध्यक्षं किञ्चित् वक्तव्यम् एवम् अहमपि कालेन बद्धः इति अहं जानामि, तथापि किञ्चित् वक्तव्यम् अस्मिन् शुभावसरे। यतोहि अद्य दीपावली पर्वणः शुभावसरे अस्य पूर्वमीमांसा शास्त्र संबद्धस्य सत्रस्य आयोजनं कृतम् इति यद्यपि अत्यन्तं सन्तोषस्यैव विषयः इति अहं चिन्तयामि। यतः मीमांसा नाम पूज्यविचारः इति। अस्मिन् शुभावसरे अयं विचारस्य प्रसङ्गः अत्र प्रकल्पितः इति। मीमांसा शास्त्रस्य स्थानं भारतीय वैदिक वाङ्मये विशिष्टम् अस्ति इति तु वयं सर्वे जानीमः। यद्यपि सर्वेषां दर्शनानाम् अथवा शास्त्राणां च मूलं भवति वेदः। अतः येन केन प्रकारेण सर्वाणि च दर्शनानि वेदसम्बद्धान्येव भवन्ति, आस्तिकदर्शनानि। तत्रापि विशेषतः पूर्वोत्तरमीमांसयोः विशिष्टं स्थानं वर्तते साक्षात् वेदार्थविषयकत्वात्। एवं तत्रापि पूर्वमीमांसायाः अपि किञ्चित् प्रकारान्तरेण विशिष्टं स्थानम् अस्ति अनुष्ठानविषये। तदुक्तं भट्टपादैः श्लोकवार्तिके मीमांसायां त्विहाज्ञाते दुर्ज्ञाते वा अविवेकतः न्यायमार्गे महान् दोषः इति यत्नोपचर्यता इति। अस्य अयम् अभिप्रायः मीमांसायाम् इह अज्ञाते कदाचित् अर्थान्तरम् अस्माभिः कल्पितम् अथवा यस्य वाक्यस्य अर्थः न ज्ञातः तथापि वाक्यार्थः अस्माभिः निर्णीतः अथवा दुर्ज्ञाते शुक्तौ रजतम् इतिवत् रज्जौ सर्पः इतिवत् अन्यथा गृहीतः तदापि अयं महान् दोषः भवति। मीमांसायां त्विह अज्ञाते दुर्ज्ञाते वा अविवेकतः। कुतः इत्युक्तौ न्यायमार्गे महान् दोषः। एतादृश अर्थं गृहीत्वा वाक्यार्थनिर्णयः क्रियते, तेन कर्मणाम् अनुष्ठानं क्रियते,
तदानीम् अनुष्ठानेपि वैकल्यं भवति। अनुष्ठाने यदि वैकल्यं भवति फलेपि वैकल्यं भवति इति तत्र भट्टपादैः घण्टावादनं कृतम्। यः अज्ञाते दुर्ज्ञाते वा अविवेकतः न्यायमार्गे महान् दोषः इति यत्नोपचर्यता इति। अतः महान् यत्नः अत्र अस्माभिः स्थापनीयः वेदवाक्यानाम् अर्थतात्पर्यनिर्णये इति। अस्य मीमांसाशास्त्रस्य अध्ययनम् अद्यत्वे किञ्चित् न्यूनम् इति वदन्ति, तथापि महान् सन्तोषः विद्वांसः स्वीय विषयेषु विशिष्टं वाक्यार्थम् उपस्थापितवन्तः इति। यतोहि प्रथमतः श्रीमद्भिः पाण्डुरङ्गी महोदयैः अभिनववेदभाष्ये मीमांसा न्यायानाम् उपयोगः इत्यस्मिन् विषये वाक्यार्थः उपस्थापितः। तत्रापि विशेषतः ऋग्वेदीयं युञ्जन्ति सूक्तं विषयीकृत्य तत्र विचारः उपस्थापितः। यद्यपि तत्र लिङ्गं कथं प्रमाणं भवति इति विशिष्य तैः विमर्शः कृतः। वेदवाक्यानां भाष्ये नाम वेदभाष्य विषये मीमांसाशास्त्रस्य उपयोगः अस्ति, तथापि तदपेक्षया यत्र अर्थनिर्णये सन्देहः भवति तत्र मीमांसाशास्त्रस्यैव उपयोगः भवेत्। मीमांसाशास्त्रस्य योगदानं सन्देहनिर्णये एव। वेदवाक्येषु यत्र अर्थनिर्णये सन्देहः भवति तत्रैव मीमांसाशास्त्रस्य विशिष्य प्रयोजनम् अस्माभिः अङ्गीकर्तव्यं भवति। किन्तु यथा ऐन्द्रियागार्हपत्यम् उपतिष्ठते इत्यत्र ऐन्द्रिया इति इन्द्रसम्बन्धी ऋचा गार्हपत्योपस्थाने विनियोगः कृतः, ऋचः विनियोगः कृतः। किन्तु गार्हपत्यम् इति द्वितीया श्रुत्या ऐन्द्रियाः ऋचः गार्हपत्योपस्थानम् अङ्गीकृतं। किन्तु कथं सङ्गच्छते इत्युक्तौ गार्हपत्यम् इति द्वितीया श्रुत्या इन्द्रसम्बन्धी ऋचा, ऐन्द्रिया इति इन्द्रसम्बन्धी ऋचा, कदाचन स्तरीरसि नेन्द्रसश्चसि दाशुषे इत्यादि इन्द्रदेवता प्रकाशकः अयं मन्त्रः। अस्य मन्त्रस्य गार्हपत्योपस्थाने विनियोगः कृतः गार्हपत्यम् इति द्वितीया श्रुत्या। किन्तु गार्हपत्यस्य कथं तत्र सम्बन्धः, यद्यपि श्रुत्या विनियोगः कृतः गार्हपत्यम् इति, किन्तु लिङ्गस्य कथं तत्र समन्वयः इत्युक्तौ तत्र गार्हपत्यो नाम अग्निविशेषः। अग्नेरपि इति ऐश्वर्ये इति धातुना निष्पन्नत्वात् तादृश ऐश्वर्यदातृत्वम् अग्नेरपि वर्तते। अग्नेनय सुपथा राये इत्यादि श्रुत्या अग्नेः ऐश्वर्यप्रदातृत्वात् तस्यापि इन्द्रशब्देन व्यवहारः सङ्गच्छते इति आशयेन अस्य मन्त्रस्य विनियोगः कृतः। तत्र लिङ्गं किं श्रुतिः का इति तत्र महान् विचारः कृतः। एवं बर्हिर्देवसदनन्दामि इत्यत्रापि बर्हिर्दामि इति लिङ्गात् शब्दसामर्थ्यरूपात् लिङ्गात् तत्र अस्य मन्त्रस्य बर्हिर्लवने विनियोगः इति तत्र मीमांसायां महान् विचारः कृतः। तद्वत् अत्र युञ्जन्ति सूक्ते युञ्जन्ति इति बहुवचनं श्रूयते, कथं तस्य विनियोगः इति विचारः श्रीमद्भिः पाण्डुरङ्गी महोदयैः कृतः। यद्यपि कर्मणि विनियोगः कल्पकारैः यत्र कृतः तदनुसारेण अस्माभिः तत्र श्रुत्यादीनां निर्वाहः कर्तव्यः तैः कृतश्च, किन्तु अर्थनिर्णये मीमांसान्यायानां विनियोगः अवश्यं वक्तव्यः यत्र सन्देहः भवति। एवमेव तत्र वेदभाष्ये मीमांसान्यायानाम् उपयोगः कथं भवति इति तैः सम्यक् विचारः उपस्थापितः। एवं तदनन्तरं श्रीमद्भिः चक्रवर्ती रामचन्द्रन् महोदयैः चोदनासूत्रार्थविचारः उपस्थापितः। यद्यपि अयं विचारः अपि महान् विषयः, यतः चोदनेति क्रियायाः प्रवर्तकं वचनमाहुः इति भाष्यं तैः उदाहृतम्। यद्यपि चोदनाशब्दः शब्दपरः, क्रियायाः प्रवर्तकं वचनम् इत्युक्तौ विधिः इति, अत एव
चोदना चोपदेशश्च विधिश्चैकार्थवाचिनः इति भट्टपादैः वार्तिके प्रतिपादितम्। एवञ्च चोदना नाम विधिः इत्यर्थः। अतश्च विधिः इति शब्दपरत्वेन भाष्यकारैरेव विवरणं दत्तम्। एवं विधिर्नाम प्रवर्तन, प्रवर्तना नाम प्रवृत्त्यनुकूलव्यापारः। अतः अत्र चोदनाशब्दः प्रवृत्त्यनुकूलव्यापारः इत्यनेन अर्थपरत्वमपि आयातम्। अतश्च विधिपर्यायत्वात् चोदनाशब्दस्य यथा शब्दपरत्वं तथैव परम्परया अर्थपरत्वमपि सिद्धं भवति। अतः चोदनाशब्दः प्राधान्येन विधिपरः एवम् अर्थपरोपि अवश्यं वक्तव्यः भवति। यथा विधिवाक्यम् इति, विधिः नाम चोदना नाम तत् बोधकं पदमपि भवति। यथा विधिः इति, विधिर्नाम विधिबोधकं पदं लिङ्गादि पदं भवति। एवं विधिः इति वाक्यमपि भवति, विधिः इति पदार्थोपि भवति इति तस्मिन् विषये चोदनासूत्रार्थविषये कथम् अस्य वाक्य सूत्रस्य भाष्यकारैः अर्थनिर्णयः कृतः इति तैः सम्यक् प्रतिपादितम्। एवं तदनन्तरं श्रीमद्भिः अनन्तकृष्णघनपाठिभिः वेदापौरुषेयत्वविषये सम्यक् विचारः उपस्थापितः। भाष्ये वेदापौरुषेयत्वाधिकरणे यानि सूत्राणि विवृतानि तानि सम्यक् आक्षेपसमाधानाभ्यां विवृतानि। यद्यपि तत्र आक्षेपः पूर्वपक्षे कृतः वेदः पौरुषेयः वाक्यत्वात् भारतादिवतो इति। अयं च नैयायिकानां पूर्वपक्षः। नैयायिकाः अपि वेदस्य पौरुषेयत्वं नाङ्गीकुर्वन्ति, किन्तु अपौरुषेयत्वेपि ईश्वरप्रणीतत्वम् अङ्गीकुर्वन्ति। तावता मीमांसकानां नैयायिकानां च कश्चन भेदः, मतभेदः। किन्तु तत्र अनुमानप्रमाणेन वेदः पौरुषेयः वाक्यत्वात् भारतादिवत् इति अनुमानेन ते नैयायिकाः वेदानां पौरुषेयत्वम् अङ्गीकुर्वन्ति। किन्तु मीमांसकैः तस्य समाधानम् एवं क्रियते, यदि वाक्यत्वरूपः हेतुः प्रतिपाद्यते अयं हेतुः व्याप्यत्वासिद्धः इति। यतः सोपाधिको हेतुः व्याप्यत्वासिद्धः इति। अत्र साध्यव्यापकत्वे सति साधना अव्यापकत्वम् उपाधिः, सोपाधिको हेतुः व्याप्यत्वासिद्धः इति। अत्र प्रमाणान्तर अवगतमूलत्वम् उपाधिः। एवञ्च अन्यत्र लोके प्रमाणान्तर अवगतम् अर्थम् एव बोधयति वाक्यं, किन्तु वेदे तु ज्योतिष्ठोमेन स्वर्गकामो जयेत इत्यादिषु प्रमाणान्तर अनवगत अर्थबोधकत्वात् अत्र प्रमाणान्तर अवगतमूलकत्वम् उपाधिः इति अत्र तस्य समाधानं कथ्यते। एवं वेदः यदि पौरुषेयः स्यात् तर्हि तत् लोकपुरुषसम्बद्धाः दोषाः अपि वेदे भवेयुः। तदा वेदस्य एकान्ततः प्रामाण्यं न स्यात्, पुरुषदोषवशात् कदाचित् प्रमाणमपि भवेत्, कदाचित् पुरुषवचनं तु कदाचित् प्रमाणमपि भवेत्, कदाचित् अप्रमाणमपि भवेत्। अतः तत्र अपौरुषेयत्वं कथम् इति साधितं। किन्तु ईश्वरः इति नैयायिकसम्मतः ईश्वरः मीमांसकैः नाङ्गीकृतः। तावता ईश्वर एव नाङ्गीक्रियते मीमांसकैः इति न चिन्तनीयं, किन्तु ईश्वरः अङ्गीकृतः। किन्तु नैयायिकसम्मतः अथवा नैयायिकैः यादृशः ईश्वरः अङ्गीकृतः तादृशः नाङ्गीकृतः। यदि देवतात्वेन ईश्वरशब्दबोध्यः कश्चन देवताविशेषः अस्ति तर्हि स च ईश्वरः अङ्गीकृतः। यथा अग्नये स्वाहा इत्यादौ अग्निः अग्निशब्दप्रतिपाद्यः देवताविशेषः अङ्गीकृतः, तद्वत् ईश्वरशब्दप्रतिपाद्यः देवताविशेषः अवश्यम् अङ्गीक्रियते एव। किन्तु वेदः न केनापि पुरुषेण रचितः इति वेदः अपौरुषेयः। अपौरुषेयत्वात् नित्यत्वम्, अवञ्च नित्यमेव नित्यरूपः वेदः नित्यरूपम् अर्थमेव बोधयति इति अत्र अनित्यार्थबोधकत्व शङ्का नोदेति इति वेदापौरुषेयत्वविषये श्रीमद्भिः घनपाठिमहोदयैः सम्यक् विचारः विमृष्टः। एवं तदनन्तरं श्रीमता आयुष्मता मञ्जुनाथभट्टेन सोमेन यजेत इति वाक्यार्थविचारः उपस्थापितः। यद्यपि सोमेन यजेत इति अस्मिन् वाक्ये पदद्वयमात्रं श्रूयते, तथापि
वस्तुतः मीमांसा ग्रन्थेषु विशिष्य मीमांसा न्यायप्रकाशे सोमेन यजेत इति वाक्यार्थः यथा विमृष्टः तथा मीमांसा ग्रन्थेषु कुत्रापि एतादृशविचारः न दृश्यते। किन्तु सामान्यतः सोमेन यजेत इति वाक्यार्थविचारः कृतः, किन्तु यथा आपदेवीये मीमांसा न्यायप्रकाशे सोमेन यजेत इति वाक्यार्थविचारः विमृष्टः, तथा अन्यत्र कुत्रापि अयं विचारः नोपलभ्यते। किन्तु अयं महान् विचारः। अनेन मीमांसकानां विमर्शनशैली कीदृशी अस्ति इति केवलं न्यायप्रकाशे विशिष्य सोमेन यजेत इति वाक्यार्थविचारे एव दृश्यते। अतश्च मंजुनाथभट्टमहोदयेन अस्मिन् सोमेन यजेत इति वाक्यार्थविषये सम्यक् सान्दर्भिकरूपेण विचारः उपस्थापितः। अन्ते च श्रीमता श्रुतिप्रियमहोदयेन प्रकरणप्रमाणस्य लक्षणं, तस्य विनियोगः, तस्य स्वरूपं च सम्यक् प्रतिपादितं। यद्यपि सामान्यतः उभयाकांक्षा प्रकरणम् इति, यद्यपि विनियोजकप्रमाणेषु षट्सु श्रुति लिंग वाक्य प्रकरण स्थान समाख्याख्येषु चतुर्थं प्रमाणं भवति प्रकरणं। सामान्यतः उभयाकांक्षा प्रकरणम् इति लक्षणं तु न्यायप्रकाशादिषु सामान्यतः कथितं। यथा प्रधानस्य अंगाकांक्षा वर्तते, ज्योतिष्टोमेन स्वर्गकामो अजेत अथवा दर्शपूर्णमासाभ्यां स्वर्गकामो अजेत इति अधिकारविधौ साध्याकांक्षायां स्वर्गादिफलं साध्यत्वेन अन्वेति, अनन्तरं करणाकांक्षायां धात्वर्थः यागः भावार्थादिकरणन्यायेन करणत्वेन अन्वेति, तदनन्तरम् इति कर्तव्यताकांक्षायां किम् इति जिज्ञासायां सन्निधौ श्रुतम् अश्रूयमाणफलकं प्रयाजादिवाक्यम् अथवा प्रयाजादीनि अश्रुतफलकानि प्रयाजादीनि वाक्य अंगानि इति कर्तव्यतात्वेन अन्वीयन्ते। एवमेव समिधो यजति इति प्रयाजवाक्येपि साध्यं प्रथमतः प्रयाजभावनायाः साध्याकांक्षा वर्तते। किं भावयेत्, मया कस्य उपकारः कर्तव्यः इति विचारे तत्र यद्यपि सन्निधौ फलं न श्रुतम्, अतः तस्य प्रयाजवाक्यस्य आकांक्षा वर्तते किं भावयेत् इति। प्रधानवाक्यस्यापि कथं भावयेत् इति आकांक्षा वर्तते। अतश्च प्रधानस्य इति कर्तव्यताकांक्षा, अंगस्य साध्याकांक्षा इति उभयाकांक्षया प्रयाजादीनां दर्शपूर्णमासाङ्गत्वम् इति अङ्गीक्रियते। यद्यपि प्रकरणं द्विविधम् इति एकः पक्षः, अधिकाराख्यं प्रकरणम् एवम् आकांक्षाख्यं प्रकरणम् इति। अधिकारो नाम अधिक्रियते अत्र इति, अधिकारः नाम पाठः। अतश्च अस्मिन् प्रकरणे पाठात्, अस्य मन्त्रस्य दर्शपूर्णमासप्रकरणे पाठात् दर्शपूर्णमासाङ्गत्वम् इत्येवं रूपेण अधिकारः कश्चन प्रकरणविशेषः। एवमेव अत्र आकांक्षा प्रकरणं तु अत्र विनियोजकप्रमाणेषु चतुर्थं प्रमाणम्। अस्मिन् विषये कथं तस्य विनियोगः इति यद्यपि भाट्टदीपिका ग्रन्थोक्तदिशा लक्षणपरिष्कारः कृतः, किन्तु तस्यापि अभिप्रायस्तु अयमेव, उभयाकांक्षा प्रकरणम् इति तु सामान्यमेव। एवञ्च तैः श्रुतिप्रियमहोदयेन तत्र प्रकरणप्रमाणविषये सम्यक् विचारः उपस्थापितः। अद्य इदञ्च मीमांसाशास्त्रविषयकं सत्रं सफलं सञ्जातम् इति अहं भावयामि। एवं एतादृशशास्त्रचिन्तनेन अत्र ये च संस्कृतज्ञाः एवं सामाजिकाः आस्तिकाश्च अत्र फलभागिनः भवन्ति, किञ्चित् तेषाम् उपयोगः भवति इति अहं दृढं विश्वसिमि। श्रीमतां कुलपतिवर्याणां देवनाथन् आचार्यवर्याणां चिन्तनद्वारा इयं गोष्ठी समायोजिता अस्ति। एवमेव अत्र शास्त्राणां संरक्षणे एवं प्रचारे च बद्धादराः सन्ति कुलपतिवर्याः। संस्कृतविश्वविद्यालयस्यापि इदमेव प्रधानम् उद्देश्यम् इति वयं सर्वे जानीमः। अतः अद्यतन गोष्ठी मीमांसाशास्त्रविषयिणी सम्यक् सञ्जाता। सर्वेपि विषयोपस्थापकाः विशिष्य स्वीय निर्दिष्टे समये निर्दिष्टेषु विषयेषु सम्यक् विवरणं दत्वा विचारान् विमृष्टवन्तः इति मम अत्यन्तं सन्तोषः सञ्जातः।
अतः अवकाशं कल्पितवद्भ्यः सर्वेभ्यः अपि अहं धन्यवादान् समर्प्य विरमामि इति शम्। धन्यवादाः। दीपावलीपर्वणः शुभावसरे इयं सभा सुसम्पन्ना। दीपावलीपर्वणः मध्येपि मीमांसाशास्त्रचिन्तनमपि पर्व एव इति भावयित्वा अस्माकम् आह्वानम् अङ्गीकृत्य आचार्याः सुब्रायभट्टमहाभागाः अध्यक्षस्थानम् अलङ्कृत्य स्थानोचितैः कालोचितैश्च वाक्यैः अस्मान् तोषितवन्तः। तेभ्यः कर्नाटकसंस्कृतविश्वविद्यालयपक्षतः हार्दान् धन्यवादान् समर्पयामि। एवमेव अस्माकम् आह्वानम् अङ्गीकृत्य वक्तारः आचार्याः VNK पाण्डुरङ्गी महोदयाः, आचार्याः चक्रवर्ती रामचन्द्रन् महोदयाः, विद्वांसः अनन्तकृष्णभट्ट महाभागाः, विद्वांसः मंजुनाथभट्ट महाभागाः एवं विद्वांसः श्रुतिप्रिय महाभागाश्च अत्र स्वाभीष्टविषयम् उपस्थापिताः सन्ति। तेभ्यः हार्दान् धन्यवादान् समर्पयामि। एवमेव विश्वविद्यालयस्य अध्यापकाः, प्राध्यापकाः, अन्ये च अध्यापकाः एवञ्च संस्कृतानुरागिणः, शास्त्रश्रद्धालवः सर्वे च अत्र ये समुपस्थिताः सन्ति तेभ्यः सर्वेभ्योऽपि हार्दान् धन्यवादान् समर्पयामि। भवतां कृते अहं समर्पयामि। धन्यवादः समायोजकानां धन्यवादः। अधुना दीपावलिपर्वणः शुभाशयाः सर्वे। कर्नाटक संस्कृत विश्वविद्यालय पक्षतः सर्वेषां कृते दीपावलिपर्वणः शुभाशयाः। अधुना शान्तिमन्त्रः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। हरिः। धन्यवादाः। धन्यवादाः सुब्रायभट्ट महाभाग। धन्यवादाः आचार्याः। प्रणामपूर्वकं धन्यवादान् समर्पयामि। दीपावली शुभकामनाय। सर्वेभ्यः धन्यवादाः। अस्तु वयं गच्छामः। पुनर्मिलामः। पुनः मिलामः। पुनः मिलामः। धन्यवादाः। नमस्कारः।